अथो श्रीमद भागवत जी महापुराण परमहंस संहितायां वैया शिक्षा अष्टम स्कंदे द्वादश अध्याय प्रारंभ श्री बद्रायणी उवाच वृषध्वजो निशम्येदं जषिद्रूपेण दानवान् महयित्वा सुरगणान् हरिः सोमम् अपाययत्। वृषमारुह्य गिरीशः सर्वभूतगणैर्भृतः सहो देव्या जजौ दष्टुं जत्रास्ते मधुसूदन सभाजितो भगवता स्वादरं सोमया भवः। सूपविष्टो उवाचेदं प्रतिपूज्यो स्मरन् हरिं श्रीमादुवाचो देवदेवो जगद्व्यापीं जगदीशो जगन्मयो सर्वेषामपि भवानां त्वम् आत्मा हेतुरीश्वरः। आदि आदि अन्तौ अस्यो आद्यन्तौ अस्यो जन्मद्योमिदं मन्नोदहं बहि। आदि अन्तौ अस्यो जन्मद्योमिदं अन्नोदहं बहि यतो वयसो नैतानि तत्सत्यं ब्रह्मोचित भवान् तवैव चरणाम्भोजं श्रेयस्काम निराशिषः विसृज्यो विसृज्येभ्यो भयतो। तवैव चरणाम्भोजं श्रेयस्काम निराशिषः विसृज्यो भयतो संज्ञं मुनयोः समुपासति। तवैव चरणाम्भोजं श्रेयस्काम निराशिषः विसृज्यो भयतो उभयतो विसृज्यो भयतु संज्ञं मुनयोः समुपासति। त्वं ब्रह्मपूर्णम् अमृतं विगुणं विशोकमानन्दमात्रमविकारो मनन्नत् अन्यत् विश्वस्य हेतु हृदयस्थिति संयमानाम् आत्मेश्वरश्च तदपेक्षतया अनपेक्षकः। त्वं ब्रह्मपूर्ण अमृतं विगुणं विशोकमानन्दमात्रमविकारो मनन्नमन्नत् विश्वस्य हेतु हृदयस्थिति संयमानानाम् आत्मेश्वरश्च तदपेक्षतयानपेक्षकः। एकहस्तमेव सदसद्वयम् अद्वयञ्च शरणं कृताकृतमिवेहो न वस्तुभेदः। अज्ञानतः स्त्वयि जनैर्विहोत विकल्पो यस्माद् गुणव्यतिकरो निरुपाधिकस्य ताङ्ब्रह्म केचिद् अवयन्ति उतो धर्ममेक। एके परं सदसतो पुरुषः परेशं ताङ्ब्रह्म केचिद् अवयन्ति उतो धर्ममेक। एके परं सदसतोः पुरुषः परेशं अन्ये अवयन्ति नवो शक्तियुतं त्वां परं केचित् महापुरुषम् अव्ययमात्मोतन्त्रं नाहं परायुरीशयो न मरीचिमुक्षा जानन्ति यद्विरोचितं खलु सत्त्वसर्गः जन्मायया मुषीतचेतस इशो दैत्यो मर्ता दयो किमुतो शश्वत् अभद्रवित्वा स त्वं समीहितमदः स्थितिजन्मनाशं भूते हितञ्च जगतो भवो बन्धमक्षौ वायुर्यथा विशति पञ्चोचराचराक्षं सर्वं तदात्मकोतयावोगमो अवोरुणत्से अवतारा मया दृष्टा रममानस्य ते गुणैः सो अहं तद्द्रष्टुमिच्छामि। जत्ते योऽसीद् वपुर्धृतं
जेनो संमोहितो दैत्यः पाययित्वाश्चामृतं सुरः तद्दिदृक्षव आयतः परं कौतूहलं हीन शिशुकुवाचो एवं अर्थी एवं अभ्यर्थितो शिशुकुवाचो एवं अभ्यर्थितो विष्णुर्भगवान् शूलपाणिना प्रहस्यो भावगंभीरं गिरिशं प्रत्यभाषतो भगवान् वाचो कौतूहलं दैत्यानां जषितवेषो मया धृतः पश्यता सुरकार्याणि गते पीयूषो भाजने तत्ते अहं दर्शयिष्यामि दिदिक्षो सुरसत्वम् कामिनां बहुमन्तव्यं संकल्पो प्रभवोदयं श्रीसुकुवाचो इति ब्रुवाणो भगवांस्तत्रैव अन्तर्धीयतो सर्वतोश्चायंश्चक्षुर्भवो आस्ते सहोमया शिशुकुवाचो इति ब्रुवाणो भगवांस्तत्रैव अन्तर्धीयतो सर्वतोश्चायंश्चक्षुर्भवो आस्ते सहोमया ततो ददर्श उपवने वरस्त्रियं विचित्रो पुष्पारुणपल्लवो द्रुमे विक्रीरन्तीं कन्दुकुलिलया लसद्दुकुलन्त्यस्तनी सनितम्भो मेखलं ततो ददर्श उपवने ततो ददर्श उपवने वरस्त्रियं विचित्रो पुष्पारुणोपल्लवद्रुमे विक्रीरतिं कन्दुकलीलया लसद्दुकुलजस्तनीतम्बो मेखलं ततो ददर्श उपवने वरस्त्रियं विचित्रो पुष्पारुणोपल्लवद्रुमे विक्रीरितं कन्दुकलीलया लसद्दुकुलपल्लवस्तनीतम्बो लज्जस्तनितम्बे मेखलम् आवर्तनोद्वर्तनो कम्पितोस्तनो प्रकिष्टो हारोरु भरै पदे पदे प्रभज्यमानानामिव मद्दतश्चलत्पदो प्रबालं नयातिं ततस्ततो दिक्षु भ्रमत्कन्दुको चापोलैर्भृशम् प्रद्विघ्नतारायतो लोलो लोचनं शरणो विभ्राजितो कुण्डल उल्लसत्कपोलो नीलालकं मण्डिताननं लसद्दुकूलं कवरिञ्चो वीक्षतां शं नह्यतिं वामकरेण बल्गुना विनिघ्नन्तीं मन्नोकरेण कन्दुकं विमोहयन्ति जगदात्ममायया तं वीक्षदेव इति कन्दुको लीलयेषाद् विडास्फुटो स्मितो विसृष्टकटाक्षमुष्टः स्त्रीप्रेक्षणो प्रतिशमीक्षणो बिल्हलात्मा नात्मानम् अन्तिक उमां सगणाक्षभेदः श्रीसुकुवाच इति ब्रुवाणो भगवान् तत्रैव अन्तर्धीयतो सर्वतोश्चारायंश्चक्षुर्भवो आस्ते सहो उमाया ततो ददर्श उपवने वरस्त्रियं विचित्रो पुष्पारुणपल्लवद्रुमे विक्रीडतिं कन्दुकलीलया लसद्दुकुलयस्तन्नितम्बे मेखलम् आवर्तनोद्वर्तनो कम्पितस्तनो प्रकिष्टो हारो उरुभरै पदे पदे प्रभज्यमानानाम् इव मद्दतश्चलत्पदो प्रबालं नयतिं ततस्ततो दिक्षु भ्रमत्कन्दुकचापलैर्भृशं प्रद्विघ्नतारायतो लोलोचनं सकर्णो विभ्राजितो कुण्डल उल्लसत् कपोलो नीलालकमण्डिताननं लसद्दुकूलं कवरिञ्च वीक्षतां संज्ञातिं वामकरेण बल्गुना निघ्नन्तीमन्नोकरेण विनिघ्नन्ती अन्नोकरेण कन्दुकं विमोहयन्तीं जगाद आत्ममायया त्वां वीक्षो देव इति कन्दुकलीलईद लीलईषद्
तं विक्षदेव इति कंदुकलीला ईषद विरास्फुटोस्मितो विसृष्ट कटाक्षमष्टो स्त्रीपेक्षण प्रतिशमीक्षण बिल्लालात्मा नात्मानं अंतिको उमां सगणांश्च वेद तस्याहाकराग्रात् स तु कंदुको जदागतो विदूरं तम अनुव्रजत् स्त्रियः वाशहो सशूत्रं लघु मारुतो अहरद् भवस्यो देवस्यो किलानुपश्यतो एवं तं रुचिरपांगिं दर्शनीयां मनोहरां दृष्ट्वा तस्यां मनश्चक्रे विसर्जन्त्यां भवो किल तया पौरहित विज्ञानस्तत्कृतो स्मरो विहलः भवान्या ऊपि पश्यन्त्या गतो ह्रीस्तत्पदं जजु सा तम आयन्तमालक्ष्यो विवस्ता भिडिता भृशं विलीयमाना वृक्षेषु हसन्ती नानुतिष्ठतो तमागच्छत् भगवान् भवो तम अन्नुगच्छत् भगवान् भव प्रमोषितेन्द्रिय कामस्य च वशं नीतः करेणमेव जुथपः सो अनु व्रजाति वेगेन गृहीत्वा अनिच्छतिं स्त्रियं केशबन्धो उपानीय बाहुभ्यां परिससज्जे सोपो गूढा भगवता करीणी यथा इतस्ततः प्रसर्पन्ति विप्रकीर्णो शिरोरुहा आत्मनं मचयित्वाङ्गु शूरर्षभो भुजान्तरात् पाद्रवत्सा पृथुश्रोणी मया देव विनिर्मिता तस्यासौ पदवीं रुद्रो विष्णुरद्भुतकर्मणः प्रत्यबद्धतो कामेन वैरीणेव विनिर्जितः तस्यानुधावतो रेतश्च स्कन्द्यामोघो रेतसः सुष्मिन् युथपस्वेव भाषिताम् अनुधावत तत्रो तत्रापतत् मह्यं रेतस्तस्यो महात्मनः तानि रूपस्य हेम्नश्च क्षेत्राणि आसं महीपते सरित् सरोषु शैलेषु वनेषु उपवनेषु च जत्रो कचासन्नृषयस्तत्रो सन्निहितो हरः सरित् सरोषु शैलेषु वनेषु उपवनेषु च जत्रो कचासन्नृषयस्तत्रो सन्निहितो हरः स्कन्ने रतसीश अपश्यद् आत्मानं जोगमाया स्कन्ने रेतसी सो अपश्याद् आत्मानं देवमायाया जडीकृतं नेपश्रेष्ठो शन्यवर्ततो कस्मलात् अथावोगतो महत्तो आत्मनो जगदात्मनः अपरिज्ञेयो विरियसो न मेने तदुहाद्भुतम् तम विक्लवमबीडमालक्ष्य मधुसूदन तम विक्लवमबीडमालक्ष्यो मधुसूदन उवाच परमपीत बिभ्रत्सान् पौरुषीं तनुं तम विक्लवमबीडमालक्ष्यो तम विक्लवमबीडमालक्ष्य मधुसूदन उवाच परमप्रीत बिभत्स्वां पौरुषीं तनुं भगवान् वाचो दृष्टा तं विबुधश्रेष्ठोषां निष्ठामात्मनि स्थितः जन्मे स्थिरूपया सौरं मोहितोऽपि अङ्गमायया श्री भगवान् वाचो दृष्टा तं विबुधश्रेष्ठोषां निष्ठामात्मनि स्थितः श्री भगवान् वाचो दृष्टा तं विबुधश्रेष्ठो सां निष्ठामात्मनि स्थितः जन्मे स्थिरूपया शैरं महितो योऽपि अङ्गो मायया को नु मे अतितरेत् मायां
विषक्तस्तृति पुमान तांगस्तानो विसृज्यति भगवान दुस्तरामकृतात्म सेयम गुणमयी माया सेयम गुणमयी माया न तम अभी भविष्यति मया समेता कालेन कालरूपेण विभागसः शिशुवाच एवं भगवता राजंसी वत्सांकेन सत्कृतः आमन्त्वतां परिक्रम सघनम सालयम जजौ आत्मांशो भूतां स्थां माया भवानी भगवान् भवो सन्मतां ऋषिमक्षानं प्रत्याचष्टाथो भारतो अयि व्यापस्त्वं अजस्य अयि व्यापस्यस्त्वं अजस्व मायां परस्य पुंसः परदेवतायाः अहं कलानां ऋषभो अपि मुह्ये जया वसु अन्ये किमुता स्वतंत्रः जं माम् अपृच्छस्त्वम् उपेत्तो जं माम् पृच्छस्त्वम् उपेत्तो योगात् सौमासहो शान्तः उपारतं वै जं माम् अपृच्छस्त्वम् उपेत्तो योगात् सौमासहो श्रान्तो उपारतं वै स एष साक्षात्पुरुषो पुराणो न यत्र कालो विशते न वेदः शिशुवाचो इति ते अभिहितस्तातु विक्रमः सङ्गद्धन्ननो सिन्धोर्निर्मथने जेनो स्थितः पृष्ठे महाजलः एतद् मुहुः कीर्तयतु अनुसृण्णोतु नो रिष्यति यातु समुद्यमः क्वचित् जदुत्तमशोको गुणानुवर्णनं समस्तो संसारपरिश्रमापहम् असद्विषयमङ्घ्रिं भावोगम्यं प्रपन्नानमृतम् अमरो वर्यानाशयत् अमरो वर्यानाशयत् सिन्धुमथ्यम् असद्विषयम् अङ्घ्रिं भावगम्यं प्रपन्नानमृतम् अमरो वर्षान् अशायत् सिन्धुमथ्यं कपटो युवतीवेशो मोहयन् यः सुरारींस्तमोत्तमहमुपसृतानां कामो पुरं नतोऽस्मि कपोटयुवतीवेशो मोहयन् जो सुरारींस्तमहम् उपसृतानां कामपुरं नतोऽस्मि इति श्रीमद्भागवत महापरमहंससंहितायां वैयासिकाम् अष्टमस्कन्धे शङ्करमोहनं नाम द्वादशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापरमहंससंहितायां वैयासिकाम् अष्टमस्कन्धे त्रयोदशोऽध्यायः प्रणम्ब शिशुवाच मनोर्विवत्सतः पुत्र शिशुकुवाच मनोर्विवत्सतः पुत्र साद्वदेव इति श्रुतः सप्तमो वर्तमानो यस्तदपत्वानि मे शृणु इक्षाकुर्नभगश्चैव धृष्टः सर्यातिरेव च नरिष्यन्तो अथो नाभागो सप्तमो दिष्ट उच्यते तरुषश्च पृषध्रश्च दशमो वोषमानुसृतः मनोर्वैवस्वतस्वैते दशपुत्राः परन्तपो आदित्या वसवो रुद्रा विश्वे देवा मरुद्गणः अश्विनाब्रीभवो राजन् इन्द्रोऽस्तेषां पुरन्दर कश्यपो अत्रिर्वसिष्ठश्च विश्वामित्र अथो गौतमः जमदग्निर्भरद्राज इति सप्तर्षयोश्रितः अत्रापि भगवज्जन्मो कश्यपाद् अदितेरभूत् आदित्यानाम् अवरजो विष्णोर्वामनरूपधृक् सङ्क्षेपतो मयोक्तानि सप्तो मन्वन्तराणि ते भविष्यानि अथो वक्ष्यामि विष्णोः शक्त्यान्वितानि च विवस्वतश्च देजाये
विश्वकर्म श्रुति उभे संज्ञा छाया चो राजेन्द्रो जे प्राग अभिहिते तबो तृतीयां बड़ो बा मेके तासाम संज्ञा सुतास्त्रयो जमो जमी साधो देवश्छाया याश्चो सुतान श्रृणु सवर्णी स्तपति कन्या भार्या संवरण सोया शनैश्चरोस्तृतीयो अभूद अशीनो बरवात्मजो अष्टमे अंतरो आयाते सावर्णी भवीत्वा मनु निर्मोको विरजस निर्मोको विरजस काद्याः निर्मोको विरजस काद्याः सावर्णी तनया निपो तत्रो देवा सुतपो विरजा अमृतो प्रवाह तेषां विरोचनसुतो बलिरिन्द्रो भविष्यति जत्रीमां जाचुमानायो विष्णवे यापदत्रयम् राद्धं इन्द्रपदं हित्वा ततो सिद्धिम् अवाप्स्यसि अवाप्स्यति जो असु भगवता बद्धो प्रीतेन सुतले पुनः निवेशितो अधिके सर्गात् अधुनास्ते शराणिवो गालोबो दीप्तमानो रामो द्रोणो पुत्रः कृपस्तथा ऋषसिंहो प्रतास्माकं भगवान् भद्रायणः इमे सप्तर्षयस्तत्र भविष्यन्ति संयोगतः तदानीम् आसते राजन् शेषे आश्रममण्डले देवगुह्यात् सरस्वत्यां सार्वभौम इति प्रभुः स्नानं पुरन्दराद्धृत्वा स्थानं पुरन्दराद्धृत्वा बलि दाश्वतीश्वरः नवमो दक्षशावर्णिर्मनुर्वरुणसंभवः के भूतो केतुर्दीप्तकेतुरित्ताद्यास्तत्सुता निपो पारा मरीचि गर्भाद्या देवा इन्द्रो अभूत्सृतः दूती मत् प्रमुखस्तत्रो भविष्यन्ति ऋषयस्ततः आयुष्मातु अम्बुधारायां ऋषभो भगवत्कला भवीताजेन संग्राध्यां त्रिलोकीं भक्षति अद्भुतः दशमो ब्रह्म सावर्णी रूपो श्लोको श्रुतो मनो तत्सूता भूरिशेणाद्य हविष्मत् प्रमुखादिजः हविष्मान् सुकृतः शत्रु जयो मूर्तिस्तदादिजः सुवासनो विरुध्याद्या देवः शम्भु सुरेश्वरः विश्वक्षेनो विसुच्यान्तु शम्भो सखं शम्भो सक्षं करिष्यति यातो शांसेन भगवान् गृहे विश्वश्रियो विभुः मनुर्वै धर्मो सावर्णिरेकादशम् आत्मवान् अनागतांस्तत्सुतांश्च सत्त्वधर्मादयो दशो विहङ्गमः कामोगमा निर्वाणरुचयोः सुरः इन्द्रस्य वैधृतस्तेषां ऋषयश्चारुनादयोः आर्यो कश्यो श्रुतस्तत्रो धर्मो सेतुरिति श्रितः वैधृत्वयां हरेरंशस्त्रिलोकीं धारयिष्यति भविता रुद्रसावर्णिराजन् द्वादशमो मनुः देवो देवो वा अनुपदेवश्च देवो वा अनुपो देवश्च देवो श्रेष्ठादयोः श्रुता ऋतो धामा च तत्रेन्द्रो देवाश्चो हरितादयोः ऋषयश्चो तपो मूर्तिः तपस्वी अग्निद्रौकादयोः स्वधामाक्षो हरिरंशः साधयिष्यति तन्मनुः अन्तरं सत्तो सहसः सुनृतयः सुतो विभुः अनुमनुस्त्रयोदशो भाव्यो देशो सावर्णिरात्मवान् चित्रोशेनो विचित्राद्रा देवो सावर्णि देहोया देवः सुकर्मो सूत्रं न संज्ञा इन्द्रो बृहस्पतिः देवः सुकर्मो सूत्रं असंज्ञा
देवासुकर्मु शुत्राम संज्ञा इंद्रो दिवस्पति निर्मोको तत्तो दर्शाद्या भविष्यन्ति ऋषयस्तदा देवो होत्रशो देवो होत्रश तनयो उपोहर्ता दिवस्पति जोगेश्वरो हरेर अंशो बृहत्वांग बृहत्वांशं भविष्यति मनुर्वा मनुर्वा इंद्रसावरणिश चतुर्दशम एष्यति उरु गंभीरो बुद्ध्याद्या इंद्रो सावरणी बिर्जजा पवित्रा चक्षुषा देवः रुचिरिंद्रो भविष्यति अग्निर्बाहु रुचिः सूचो पवित्रा चक्षुषा देवा पवित्रा चक्षुषा देवः शुचिरिंद्रो भविष्यति अग्निर्बाहु शुचिः शुद्धो मागदाद्यः तपस्विनः शत्रायणस्य तनयो बृहद्भानुस्तदा हरिः विनोतायं महाराजो क्रियातन्तुनो वितन्विता राजं चतुर्दशैस्तानि राजं चतुर्दशैतानि त्रिकालानुगतानि ते प्रत्यानि अभिमिर्तो कल्पो युगसहस्रपर्ययो राजां चतुर्दशैतानि त्रिकालानुगतानि ते प्रत्यान्येभिर्मितो कल्पो योगसाहस्रपर्ययोः इति श्रीमद्भागवते महापुराणे परमहंस संहितायां वैया शिक्षां अष्टमस्कन्धे मन्वन्तरानुवर्णनं नाम त्रयोदशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंस संहितायां वैया शिक्षां अष्टमस्कन्धे चतुर्दशोऽध्यायः प्रारम्भ श्रीरज उवाच मन्वन्तरीश भगवान् यथा मन्वादयस्तु इमे जस्मिन् कर्माणि येन ये येन नियुक्तास्तद् वदस्य मे श्रीरज उवाच मन्वन्तरीषु भगवान् यथा मन्वादयस्तु इमे जस्मिन् कर्माणि येन नियुक्तास्तद् वदस्य मे श्रीऋषि उवाच मनवो मनुपुत्राश्च मुनयश्च महीपति इन्द्रः सुरगणश्चैव सर्वे पुरुषो शासनः यज्ञादयो या कथितः पुरुषस्तनवो नृपो मन्वादयो जगज्जात्रां नयन्त्यभिप्रचोदितः चतुर्जुगान्ते कालेन ग्रस्तान् श्रुतिगणान् यथा तपसा ऋषयो अपश्यन् यतो धर्मः सनातनः ततो धर्मं चतुष्पादं मनवो हरिणोदितः युक्तः सञ्चारयन्ति अध्यासेष्वे काले महिं निप पालयन्ति प्रजापाला यावदन्तं विभागशः यज्ञभागो भुजो देवा ये च तत्रान्निताश्च त्वयि इन्द्रो भगवता दत्त्या त्रैलोक्यश्रियमूर्जितं भुञ्जानुपाति लोकं स्त्रीनो कामं लोके प्रवर्षति ज्ञानञ्चानुयुगं ब्रुते हरिः सिद्धो स्वरूपधृक् ऋषिरूपधरो कर्म योगं योगेशो रूपधृक् स्वर्गं प्रजेशरूपेण दस्युन हन्याद् शराळ वपुः कालरूपेण सर्वेषाम् अभवायो पृथग्गुणः स्तुयोमानो जनै रेभिर्मायया नामरूपया विमोहितात्मोभिर्नानादर्शनैर्न च दृश्यते एतत् कल्पो विकल्पस्य प्रमाणं परिकीर्तितं यत्रो मन्वान्तराणि आहु चतुर्दशो पुराविदः इति श्रीमद्भागवते महापुराणे परमहंससंहितायां वैया शिक्षां अष्टमस्कन्धे चतुर्दशोऽध्यायः समाप्तः।
अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां अष्टमस्कन्धे पञ्चोदशोऽध्यायः प्रारम्भः श्रीरजुवाच बलेः पदत्रयं भूमिः कस्माद्धौरि रजाचत भूतेश्वरः कृपणवत् लब्धार्थ उपी बबन्धतम् एतत् विदितुमिच्छामो महत्कौतूहलं हि न जाचायेश्वरस्य पूर्णस्य बन्धनं चापि अनागशः श्रीसुकवाजितो श्रीसुकवाच पराजितो श्रीरसूभिश्च हापितो हीन्द्रेण राजन् भृगुभिः जीवितः सर्वात्मना तानो अभयत् भृगून बलिः शिष्यो महात्मा अर्थो निवेदनेन त्वं ब्रह्मणो भृगवः प्रियमाना अजाजयन् विश्वोजितात्रीनाकं जिगीषोमानं विधिना अभिषिच्यो महाभिषेकेन महानुभावा ततो रथः काञ्चनो पत्रो नद्धो हयाश्चो हर्यश्चो तुरङ्गो वर्णः ध्वजश्च सिंहेन विराजमानो हुताशनादाशो हविर्भिरिष्टात् ततो रथः काञ्चनो पत्रनद्धो हयाश्चो हर्यश्चो तुरङ्गवर्णः ध्वजश्चो सिंहेन विराजमानो हुताशनाद् आशो हविर्भिरिष्टात् धनुश्च दिव्यं पुरटो उपनद्यं तूर्णौ वरिक्तौ कवचश्च दिव्यं पीतामहस्तस्य ददौ च माला अम्लान् पुष्पान् जलजञ्च शुक्रः एवं स विप्रार्जितो एवं स विप्रार्जितो जोधनार्थस्त्वयि एवं स विप्रार्जितो जोधनार्थस्त्वयि कल्पितो सस्तायनो अथो विप्राणो प्रदक्षिणीकृतो कृतो पुनामः प्रह्लादम् आमन्तो नमश्चकार आरुध्यो रथं दिव्यं भृगुदत्यं महारथः सुस्रग्धो रथो अथो सन्नज्यो धन्नी खर्गी धृतेषु धृतेषु धि हेमाङ्गोदलशद्बाहु स्फुरत्मकरकुण्डलः रराजो रथो मारुरो धिष्णस्त इव हब्बराटो तुल्यैशर्यो बलश्रीभिः सजूथैर्दैत्योजूथपै पिबद्भिरिव खं दृग्भिर्दहद्भिः परिधिनिव वृतो विकर्षत् महतीमासूरिं ध्वजिणीं विभुः जजौ इन्द्रो पुरं स्पृद्धा कम्पयन्निवरोदसी रम्याम् उपोवनोद्यानैः श्रीमद्भिर्नन्दनादिभिः कूयद्विहङ्गो मिथुनैर्गायद्मत्तो मधुव्रतैः प्रवालो फलो पुष्पोरु भारो शाखामरुद्रुमयि हंसो सारसोश्चक्राहवो कारण्डवो बकुलाकुलः नलिन्नो यत्रो क्रीडन्ति प्रमदः सुरसेविताः आकाशो गङ्गया दिव्या गीतां परीकभूतया प्रकारेण अग्निवर्णेन शाचालेन उन्नतेन च रुक्मपट्रो कवाटैश्च दारैः स्फटिकगोपुरैर्जुष्टां विभक्तो प्रपथां विश्वकर्म विनिर्मितां सभाचत्वररथाढ्यां विमानैर्नार्बुदैर्युतां श्रृङ्गाटकैर्मणिमयैर्वज्रो विद्रोमवेदिभिः यत्रो नित्यो वयोरूपः श्यामा विराजवासस भ्राजन्ति रूपवन्नार्यो अर्चीभिरिवो वन्ययो शुरस्त्री केशो विभ्रष्टो नवो
सौगंधिको स्रजाम तत्रामोदोम उपादायो मार्गो आवाति मारुतः हेमोजालो लक हेमोजालाक्ष निर्गच्छत धूमेना गोरु गंधिना पांडरेना प्रतिच्छन्न मार्गे यान्ति सुरप्रियः मुक्तो बीतानैर मणि हेमो केतु भीर नाना पताका बलो भीर भिराब्रितम मुक्ता बीतानैर मणि हेम केतु भीर नाना पताका बलिभिर भिराब्रितम शिखंडी पारावतो भृंगो नादीतम वैमानिको स्त्री कलोगीतमंगलम मृदंगो संख्यानो कुदुंदु भीष्वनै शौतालो बिना मूरु जेष्ठो वेणुभिः नित्वै शाबाद्वै रूपोपदेव गीतकोई मनोरमां सप्रभया जीतो प्रभम मृदंगो संख्यानो कुदुंदु भीष्वनै शौतालो बिना मूरु जेष्ठो वेणुभिः नित्वै शाबद्वै आवद्वै रूपोपदेव गीतकोईर मनोरमं सप्रभया जीतो प्रभां जां न व्रजन्ति अधर्मिष्ठा खला भूतद्रुहो शटहा मानिनः कामिनो लुब्धा एभिर्हीना व्रजन्ति यत् तां देवोधानिं स बरूथि निपतिर्वहि समन्तात् रुरुधे प्रतन्याया त्वां देवधानिं स बरूथि निपतिर्बहि समन्ताद् रुरुधे प्रतन्याया आचार्य दत्यं जलदं महास्वनं दद्मु प्रजुञ्जन् भयमिन्द्रजोषितं मघवांस्तम् अभिप्रेत्त बलेः परममुद्दमं सर्वो देवगणो पेतो गुरुमेतत् उवाचः भगवन् उद्दमो भूयानो बलिर्नो पूर्ववैरिन भगवन् उद्दमो भूयान् बलिर्नो पूर्वो वैदिनः अभिषज्यमिमं मन्ये केनाशित् तेजोऽसो उर्जितः नैनं कश्चित् कुतो वापि प्रतिबोढुं मदीश्वरः पिबन्निवो मुखेनेदं लिहन्निवो दिशो दशो दहन्निवो दिशो दृग्भि संवार्ताग्निरिव उत्थितः ब्रूहि कारणमेतस्यो ब्रूहि कारणमेतस्यो दुर्धर्षत्वस्यो मद्रिपो ओजोहो सहो बलं तेयो जतो एतत् समुद्दमः श्रीगुरुर्वाच जानामि मघवन् शत्रुर् उन्नतेरस्य कारणं शिष्ययोरुपभृतं तेयो भृगुभिर्ब्रह्मवादिभिः ओजस्वीनं बलिं जेतुं न समर्थ अस्ति कश्चन भवद्भिधो भवानुवापि वर्जयित्वेश्वरं हरिं विजेष्वति न कोऽपि एनं ब्रह्मते यः समेधितं नाशो शक्तः पुरः स्थातुं क्रीतान्त अशो यथा जनः तस्मात् निलयम् उत्सृज्यो जूयं सर्वे त्रिविष्टवं यातो कालं प्रतीक्षन्तो यतो शत्रोर्विपर्यय एषो विप्रो बलोदर्कहो संप्रत्युर्जितो विक्रम एषो विप्रो बलोदर्कः सम्प्रोति उर्जित विक्रमः तेषां मेवापमानेन सानुबन्धो विनक्षति एवं सुमन्त्रितार्थास्ते गुरूणार्थानुदर्शिना हित्वा त्रिविष्टपं जगमुर्गीर्वाणः कामरूपिणः देवेषु अथो निलीयेषु बलिर्भैराचनपुरीं
देवोधानिम अधिष्ठाय वशम निन्ने जगत्त्रयम् एवं विश्व जयिनम शिष्यम भृगवः शिष्यवत्सलः सतेनो हयो मेधानम अनुव्रतम अजाजयन् ततःस्तनु भावेन भुवनत्रयो विस्तृतं कीर्तिं दिक्षु वितन्वानः सरेजो उडुराडिबो भुभुजे च श्रियं स्पृध्वां दिजो देवोपोल्लब्धितां कृतो मिवात्मानं मन्नमान महामनः इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्षां अष्टमस्कन्दे बलिर्विजयो नाम पञ्चोदशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्षां अष्टमस्कन्धे षोडशोऽध्याय प्रारम्भ। शिशुकुवाच एवं पुत्रेषु नष्टेषु देवमाता अदितिस्तदा हृते त्रिविष्टपे द्वैत्वै पर्जोतपद् अनाथवत् एकदा कश्यपहस्तस्या आश्रमं भगवानागत् निरुत्सवं निरानन्दं समाधिर्विरतश्चिरात् स्वपत्नीं दीनोवदनां कृतासन परिग्रह सभाजीतो यथान्नायमिदम् आहो कुरुद्वः उपि अभद्रं न विप्राणं भद्रे लोके अधुना आगतं न धर्मस्यो न लोकस्यो मृत्योर्छन्दानुवर्तिनः उपि वा अकुशलं किंचित् गृहेषु गृहमेधिनी धर्मस्वार्थस्य कामस्य यत्रो योगो हि अयोगीनां उपि अतिथयो अभ्येत्यो कुटुम्ब्यासक्तयातया गृहाद् अपूजितजातः प्रत्युत्थानेन वा कचित् उपि गृहेषु जेषु अतिथयो नार्चिता सलिलैरपि यदि निर्यान्ति ते नूनं फेरुराजगृहोपमः उपि अग्नयस्तु बेलायं न हुता हविषा सति तयोद्विग्नधिया भद्रे प्रोषिते मयि कर्हिचित् यत्पूजया कामो धुगानो जाति लोकानो गृहान्वितः ब्रह्मणो अग्निश्च वै विष्णुः सर्वो देवात्मनो मुखम् उपि सर्वे कुशलिनः स्तवो पुत्रा मनस्विनी लक्षये अशस्तमात्मनं भवत्वा लक्षणैरहम् श्री आदितिरुवाच भद्रं द्विजोगवं ब्रह्मन् धर्मनश्याशो जनस्य च त्रिवर्गस्य परं क्षेत्रं गृहो मेधिन गृहा इमे अग्नयो अतिथयो भृत्वा भिक्षवो ये च लिप्सवो सर्वं भगवतो ब्रह्मन् ननु ध्यानात् न रिष्यति कोनुमे भगवान् कामो न सम्पद्येत मानसः यस्या भवानो प्रजाध्यक्षो एवं धर्मानो प्रभाषते तवैव मारीचो मनः शरीरजः प्रजा इमः शक्तो रजस्तमोयुषः समो भगवान् ताशु असुरादिषु प्रभु तथापि भक्तं भजते महेश्वरः तस्माद् ईशो भजन्ता मे श्रेयोश्चिन्तयु सुव्रत हतश्रियो हतस्थानानो सपत्नै पाहि न प्रभु परैर्विवासितासाहं मग्ना व्यसनसागरे वैसर्जं श्रीर्यशोस्थानं हृतानि प्रबलैर्मम तथा तानि पुनः साधु
प्रपद्येरनो ममात्मजः तथा विदेहि कल्याणं धिया कल्याणो कृत्तमः। श्री सुकुवाचो एवं अभ्यर्थितो आदित्या कस्तामा कस्ताम आहो स्मयन्निव अहो मयावलं विष्णो स्नेहो बद्धो मिमं जगत् क देहो भौतिको अनात्मा क चात्मा प्रकृते परः कशोके पति पुत्राद्या मोह एव हि केवलं उपोत्तिष्ठस्यो पुरुषं भगवन्तं जनार्दनं सर्वभूतो गुहावासं वासुदेवं जगद्गुरुं सविधाश्वति ते कामानो हरिर्दिनानुकम्पानो अमोघा भगवद्भक्तिर्नेतरेति मतिर्ममो। श्री अदितिरुवाच केनाहं विधिना ब्रह्मन् केनाहं विधिना ब्रह्मन् न पस्ताश्ये जगत्पतिं। श्री रदितिरुवाच केनाहं विधिना ब्रह्मन् न उपस्ताश्ये जगत्प्रतिं यथा मे सत्त्वसंकल्पो विदध्यात्स मनोरथम् अदिश त्वं द्विजश्रेष्ठो विधिं तदुपाधावनम् आशुतुष्यति मे देवः सिदन्त्या सहो पुत्रकै। श्रीकश्यप उवाच एतत् मे भगवान् कृष्णः प्रजाकामस्व पद्मज जदाहो ते प्रवक्ष्यामि व्रतं केशवतूषणं। श्रीकश्यप उवाच एतत् मे भगवान् कृष्णः प्रजाकामस्व पद्मजः जदाहो ते प्रवक्ष्यामि व्रतं केशवतूषणं फाल्गुनश्यामलेपक्षे दादोशार्हं पयोव्रतम् अर्चयेत् अरविन्दाक्षं भक्त्या परमयान्वितः। सिनीवाल्यां मृदालिप्यो स्नायात् क्रोरो विदीर्णया यदि लभ्येत वै श्रोतस्येतं मन्त्रमिदं मुदीरयेत्। सिनीवाल्यां मृदालिप्यो स्नायात् क्रोरो विदीर्णया यदि लभ्येत वै श्रोतस्येतं मन्त्रम् उदीरयेत्। त्वं देवादिवराहेण रसायः स्थानमिच्छता उद्धृत्तासि नमस्तुभ्यां पाप्मानं मे प्रणाशयो निर्वृत्तितात्मनियमो देवं अर्चयेत् समाहितः अर्चायं स्थण्डिले सूर्ये जले वह्नौ गुरौ अपि नमस्तुभ्यां भगवति पुरुषाय मीहसे सर्वभूतो निवासाय वासुदेवाय साक्षिणे नमो व्यक्ताय सूक्ष्माय प्रधानपुरुषाय च चतुर्विंशद्गुणज्ञाय गुणसंख्यानहेतवे नमोद्दिशिष्णे त्रिपदे चतुःशृङ्गाय तन्तवे सप्तोहस्ताय यज्ञाय त्रयी विद्वात्मने नमः। नमः नमः शिवाय रुद्राय नमः शक्तिधराय च सर्वविद्याधिपतये भूतानां पतये नमः। नमो हिरण्यगर्भाय प्राणाय जगदात्मने योगैसर्ज शरीराय नमस्ते योगहेतवे नमस्ते आदिदेवाय साक्षीभूताय ते नमः। नारायणाय ऋषये नरायो हरये नमः। नमो मरकतश्यामो वपुषे अधिगतश्रिये केशवाय नमस्तुभ्यां नमस्ते पीतवाससे त्वं सर्वो वरदो पुंसां वरेण्यो वरदर्षभ अतस्ते श्रेयसे धीरः पदा पादुरेणु उपाससे। अन्योवर्तन्त यं देवः श्रीश्च तत्पादो पद्मयु स्पृहन्तु इवामोदम्।
भगवान में प्रसीदताम एतवैर मंत्वैर ऋषिकेशम आवाहनम आवाहन पुरस्कृतम एतवैर मंत्वैर ऋषिकेशम आवाहन पुरस्कृतम अर्चयित श्रद्धया युक्त पद्मोपस्पर्शनादिभिः अर्चित्वा गंधो माल्याद्वै पयसा स्नापयो स्नापयद्विभुम् अर्चित्वा गंधोमाल्याद्वै पयसा स्नापयद्विभुम् वस्त्रोपोबीताभरणो पद्मोपस्पर्शोनिष्टतः गंधोधूपादिभिश्चार्चित् द्वादश अक्षरो विद्या श्रीतं पयसि नैवेद्यं साल्यान्यं विभवेशति ससर्पी सगुणं दत्या जुहुयात् मूलविद्या निवेदितं तद्भक्तायु ददात् भुञ्जीतो वासयं दत्या अचमनं अर्चित्वा ताम्बूलं च निवेदयत् जपेद अष्टोत्तरं जपेद अष्टोत्तरश्वतं स्तुवति स्तुतिभिः प्रभुं कृत्वा प्रदक्षिणं भुवौ प्रणमे दण्डवत् मुदा कृत्वा स कृत्वा शिरसि तत्श्रेयं कृत्वा तत् कृत्वा शिरसि तत्शेषां कृत्वा शिरसि तत्शेषां कृत्वा शिरसि तत्शेषां देवम् उद्वासयेत्ततः द्यावोरानो भोजयेत् विप्रानो पायसेन यथोचितं भुञ्जीतो त्वयिरनुज्ञातः श्रेष्ठः शेषं सभाजित्वै ब्रह्मचर्यथोत् तद्यात्रां सोभूते प्रथमे अहनि स्नातो शुचिर्यथोक्तेन विधिना सुसमाहितः पयसा स्नापयित्वार्चित् यावद्व्रतो समापनं पयोभक्षो व्रतोमिदं चरेत् विष्णोर्चनाद्वितः पयोभक्षो व्रतमिदं चरेत् विष्णोर्चनाद्वितः पयोभक्षो व्रतमिदं चरेद् विष्णु अर्चनाद्वितः पयोभक्षो व्रतमिदं चरेद् विष्णोर् अर्चनाद्वितः पूर्ववत् जुहूयात् अग्निं दक्षिणांश्चापि भोजयेत् एवं तु अहोरः कुर्यात् द्वादशहं पयोव्रतं हरेरेवाराधनं हरेरेवाराधनं होमोमर्हनं द्विजोतर्पणं प्रतिपद्दीनमारभ्यो यावच्छुक्लत्रयोदशीं ब्रह्मचर्यम् अधः स्वप्नं स्नानं निषेवनं चरेत् त्रिशवनं चरेत् प्रतिपद्दीनम् आरभ्यो यावच्छुक्लत्रयोदशीं व्रतोचर्यम् अधः स्नप्नं स्नानं त्रिशवनं चरेत् वर्जयेत् अशदालापं भोगानुच्चावचांस्तथा अहिंस्रः सर्वभूतानां वासुदेवपरायणः त्रयो दशाम् अथो विष्णुः स्नपनं पञ्चोक्वैर्विभु कारयच्छत्रो शस्त्रो दृष्टेन विधिना विधिको विदयि पूजाञ्च महतां कुर्यात् वित्तो साक्षो विवर्जितः चोरुं निरुपोपयसि शिपिविष्टायो विष्णवे सूक्तेन तेन पुरुषं जजेतो सुसमाहितः नैवेद्यं चाति गुणवद्दद्यात् पुरुषोत्तुष्टिदं आचार्यं ज्ञानसंपन्नं वस्त्रावरणधेनुभिः तोषयेत् ऋत्तियश्चैव तद्विध्याराधनं हरेत्
तद्विद्यारा तद्विधि आराधनम हरि भोजयत्वानो गुणोवता सदन्नेन शुचिस्मिते अन्यांश्च ब्राह्मणानो शक्ताजे च तत्रो समागतः दक्षिणां गुरुवे दद्यात् ऋत्विग्भ्यश्च यथार्हतो अन्यादेनाश्वापाकांश्च प्रीणयेत् समुपागतानो भुक्तो वत्सु च सर्वेषु दीनांधो कृपणादिषु विष्णुस्तत्प्रीणनं विद्वान् भुञ्जीत सहो बन्धुभिः नित्यो नित्यो बादित्रो गीतैश्च स्तुतिभिः स्वस्ति वाचकैः कारयेत्तत्कथाभिश्च पूजां भगवतो अहन्यहम् एतत् पयोव्रतं नाम पुरुषाराधनं परं पितामहेनाभिहितं मया ते समुदाहृतं तञ्चानेन महाभागे सम्मक्चीर्णेन केशवम् आत्मना शुद्धभावेन नियतात्मा भजाभयम् अयं वै सर्वो जज्ञाक्षः सर्वव्रतमिति श्रुतं तपः सारमिदं भद्रे दानञ्चेश्वरतर्पणम् त एव नियमः साक्षात् त एव च यमोत्तमः तपोदानं व्रतं यज्ञो येन तुष्यति अधक्षजः तस्माद् एतत् व्रतं भद्रे प्रयता श्रद्धाचर श्रद्धयाचरो भगवान् परितुष्टति वरान् आशु विदास्वति इति श्रीमद्भागवत जी महावर परमहंस संहितायां वैयासिक्यां अष्टमस्कन्दे कश्यपादीति संवादे पयव्रतकथनं नाम षोडशोऽध्यायः समाप्तः अथो श्रीमद्भागवत जी महावर परमहंस संहितायां वैयासिक्यां अष्टमस्कन्दे सप्तदशोऽध्यायः प्रारम्भः श्री सुकुवाच इत्युक्ता सादिति राजनो स भर्ता कश्यपेन वै अन्नतिष्ठत् व्रतमिदं द्वादशाहम् अतन्द्रिता चिन्तयन्ति एकया चिन्तयन्ति एकया बुद्ध्या महापुरुषमीश्वरं प्रगिज्यत् इन्द्रियो दृष्टाश्वानो मनसा बुद्धिसारथिः मनश्चैकाग्रया बुद्ध्या भगवती अखिलात्मनि वासुदेवे समाधायो चचारः पयोव्रतं तस्याः प्रादुरभूत्ता तु भगवान् आदिपुरुषः पीतो वासाश्चतुर्वायुः शङ्कुचक्रगदाधरः त्वं नेत्रो गोचरं वीक्षो सहसोत्थाय सादरं ननाम भुवि कायेन दण्डवत् पृथिवीवला सोत्थायो बद्धाञ्जलि रीडितुं स्थिता नोत्सेहे आनन्दो जलाकुलीक्षणः सोत्थायो बद्धाञ्जलि रीडितुं स्थिता नोत्सेह सोत्थायो बद्ध्याञ्जलि इडितुं स्थिता नोत्सेहो आनन्दजलाकुलेक्षणा बभूवो तुषिं पुलकाकुलाकृतिः स्तद्दर्शनाति उत्सवगात्रो बेपथु प्रीत्वा शनैर्गद्गदया गिरा होरिं तुष्टाभूषा देवी अदिति कुरुद्वह तद्वीक्षतीशा पीबतीव चक्षुषा रमापतिं यज्ञपतिं जगत्पतिं श्री अदितिरुवाच यज्ञे स यज्ञो पुरुषाच्युततीर्थपादो तीर्थश्रवः श्रवणमङ्गलनामधेयो आपन्नलोको वृजनोपोषमो दयाद्दो सन्न क्रीधीशो भगवन्नसि दीननाथः विश्वायो विश्वभवनस्थितिसंयमायो स्वैरं गृहीतो पुरुषशक्तिगुणायो हुम्ने षष्ठायो षष्यद् उपोबृंहितो पूर्णो बोधव्याप्यादितात्मोत्तमसे हरये नमस्ते आयुः परं वपुरभीष्टो मत् अभीष्टम् अतुल्य लक्ष्येर्दोर्भूरो भूरोषः सकलो योगगुणा स्त्रीवर्गः ज्ञानञ्च केवलम् अनन्तो भवन्ति तुष्टाद्
तत्तो नीनाम किमु स पत्नो जयादि राशि आयुः आयुः परम बपुरभिष्टम अतुल्य लक्षीर दोर भूरासा भूरासा सकल जोगो गुणास्त्री वर्ग ज्ञानंचो केवलम अनंतो भवन्ति तुष्टात् तत्तो नेनाम किमु सपत्नो जयादि राशि विशायो विश्व भवन स्थिति संयमायो स्वैरम गृहीतो पुरुष शक्ति गुणाय भूमने स्वस्थायो शश्वत उपोबृंहितो पूर्णो बोधव्यापादितात्मो तमसि हरये नमस्ते आयुः परम भोपु रविष्टो मतुल्यो लक्षीर दोर दोक्षुद्दो भूरसा सकलो जोगो गुणास्त्रिवर्गः ज्ञानंचो केवलम अनंतो भवन्ति तुष्टात् तत्तो नीनाम किमु स्वपत्नो जयादिराशिः विश्वायो विश्वभवनो स्थिति संयमायो स्वैरम गृहीतो पुरुषो शक्ति गुणायो भूमने शस्तायो शश्वत उपबृंहितो पूर्णो बोधव्यापादितात्मो तमसि हरये नमस्ते आयुः परम बपुरभीष्टम अतुल्य लक्षीर दो भूरसा सकलो योग गुणास्त्रीवर्ग ज्ञानंच केवलम अनंतो भवन्ति तुष्टात् तत्तु नीनाम किमु स्वपत्न जयादिराशिः शिशुकुवाचो आदित्वैवं तुष्टो राजन् भगवानो पुष्करेक्षणः क्षेत्रज्ञो सर्वभूतानां इति होवाचो भारतो शिवभगवानुवाचो देवो मातर्भवत्या मे विज्ञातं चिरकांक्षितं यत् सपत्नैर्हितश्रीणां चाबीतानां सदामतः तानो विनिर्जित्य समरे दुर्मदान असुरोर्षवान् प्रतिलब्ध जयश्रीभिः पुत्रैर्इच्छसि उपासितुम् इन्द्रो ज्येष्ठैः सतनयैर्हतानं युधि विद्दिशां स्त्रियो रुदतीराशाद्यो द्रष्टुम् इच्छसि दुःखितः आत्मोजानो सुसमृद्धांस्त्वं प्रत्याहृतो यशश्रियः नाकोपिष्टम् अधिष्ठायो क्रीडतो द्रष्टुमिच्छसि प्रायेण अधुना ते असुरजूथनाथ अपारणीया इति देवि मे मतिः यत्ते अनुकूलेश्वर विप्रो गुप्ता न विक्रमस्तत्रो सुखं ददाति अथापि उपायो मम देवी चिन्तः सन्तोषी सस्तस्यो व्रतचर्जयाति ममार्चनं नार्हति गन्तुम् अन्यथा श्रद्धानुरूपं फलहेतुकत्वात् तयार्चितश्चाहम् अपत्वगुप्तये पयोव्रतेन आनुगुणं समीरितः सांशेन पुत्रत्वम् उपेत्तो ते सुतानो गुप्तास्मि मरीचस्तपस्याधिष्ठितः उपाधावो पतिं भद्रे प्रजापतिमकलमसं मां च भावयति पत्तौ रेवं रूपम् अवस्थितं नैतात् परस्मा आख्येयं पृष्टायापि कथञ्चन सर्वं सम्पद्यते देवी देवगुह्यं सुसंवृतं शिशुकुवाचो एतावत् उक्त्या भगवांस्तत्रैव अन्तर्धीयत आदिति दुर्लभं लब्ध्या हरेर्जन्मात्मनि प्रभः उपाधावत् पतिं भक्त्या परया कृतो कृत्ववत् स वै समाधियोगेन कश्यपस्तदबुद्धत प्रविष्टमात्मनि हरेरंशं हि अभीतथिक्षण सोऽदित्वां वीर्यमाधत्तो तपसा चिरोसंवृतं समाहितमना राजन् दारुण्यग्नि यथा अनिलः अदितेरधिष्ठितं गर्भं भगवन्तं सनातनं हिरण्यगर्भो विज्ञानो समीरे गुह्यनामभिषि ब्रह्मवाचो जयो उरुगाय भगवन् उरुक्रम नमो अस्तुते
नमो ब्राह्मण देवाय त्रिगुणाय नमो नमः। नमस्ते कृष्णगर्भाय वेदगर्भाय वेधसे त्रिनाभाय त्रिपिष्टाय शिपिविष्टाय विष्णवे त्वमादिरन्तो भुवनस्य मध्यम अन्तःशक्तिं पुरुषं जमाहु कालो भवानक्षीपत् अक्षीपति इशो विश्वं श्रोतु यथान्तः पतितं गभीरं त्वं वै प्रजानं स्थिरोजङ्गमानं प्रजापतीनाम् असि शम्भविष्णुः दिवौकसां देवो दिवश्चात्यानं दिवौकसां देवो दिवश्चत्तानं परानं नौरीवो मज्जतो अप्सु। इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां अष्टमस्कन्धे सप्तदशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां अष्टमस्कन्धे अष्टादशोऽध्यायः प्रारम्भः। श्रीसुकुवाच इत्थं विरिञ्च स्तुतकर्मवीर्यः प्रादुर्बभूवामृतो भूरादित्यं प्रदित्यं चतुर्भुजः शङ्खो गदाब्जो चक्रः पिशाङ्गवासा नलिनायोत्तीक्ष्णः श्यामावदातो झसराजकुण्डलो तु ईषत् उल्लसत् श्रीवदनाम्बुजः पुमानो श्रीवत्सवक्षा बलयाङ्गोद उल्लसत् किरीटो कञ्चीगुणचारु नुपुरः व्रत मधुव्रतो ब्रातो विघुष्टयासया मधुव्रतो ब्रातो विघुष्टयासया विराजितः वनमालया हरिः प्रजापतिर्भीष्मस्तमः सरोचिषा विनाशयन् कण्ठो निविष्टो कौस्तुभः दिशः प्रदे प्रसेदु दिशः प्रसेदु सलिलाशयस्तदा प्रजा प्रहिष्टा ऋतवो गुणान्वितः दौरन्तरिक्षं क्षितिरग्निजिह्वा गावो द्विजः संजर्हिषूर्णागश्च श्रोणायं श्रावणो द्वादश्यां मुहूर्तेरभिजिति प्रभु सर्वे नक्षत्रताराद्दाश्चक्रुस्तज्जन्मदक्षिणं द्वादश्यां सवितात्तिष्ठत् मध्वन्दीन गतो नृप विजया नामोऽसा प्रक्ता जस्यां जन्म विदुर्हरिः शङ्खो दुन्दुभयो नेदुर्मृदङ्गो प्रणवानकः चित्रो बाधितो तुर्यानं निर्घोषस्तुमुलो अभवत् प्रीताश्चाप्सरसो अनृत्तनो गन्धर्वपवराजज्ञुः तुष्टुभूर्मुनयो देवा मनवहु पितरो अग्नयुः सिद्धो विद्याधरुगणा स किङ्पुरुषकिन्नरः चरणा जक्षो रक्षांसि सुपर्णा भुजगोत्तमः गायन्तो अतिप्रशंसन्तो नृत्यन्तो विबुधानुगः आदित्या आश्रमोपदं कुसुमयि समा समवाकिरन् दृष्टा अदितिस्त्वं दृष्ट्वा अदितिस्त्वं निजगर्भसम्भवं परं पुमांसं मुदमापविस्मिता गृहीतदेहं निजयोगमायया प्रजापतिश्चाहो जयेति विस्मितः यद्वोपुर्भाति विभूषणयूधैरव्याक्तो चिद्व्यक्तमध्यारयद्धरिः बभूवो तेनैव स वामनो वटुः सम्पश्यतोर्दिव्यो गतिर्यथा नटः त्वं वोटुं वामनं दृष्ट्वा मोदमाना महर्षयोः कर्माणि करयामासु पुरस्कृतः प्रजापतिं तस्य उपनीयमानस्य सावित्रीं सवितावब्रीत् बृहस्पतिर्मम सूत्रं मेखलां कश्यपु अददत् ददौ कृष्णाजिनं भूमिर्दण्ड्यं सोमो वनस्पतिः कौपीनाच्छादनं माता दौश्छत्रं जगतोपतिः कुमुण्डूलं वेदगर्भो कुशानो सप्तर्षयो ददुः अक्षोमालं महाराजो सरस्वत्याब्बायत् अब्बयात्मनः तस्मा इति उपो
नितायु यक्षराटो पत्रिकामदत् भिक्षां भगवती साक्षाद साक्षाद उमा अदत् अम्बिका सती स ब्रह्मो वर्चस्येनैव सभां संभावितवपुः ब्रह्मर्षि गणो संघुष्टं मत्योरोचितो मारिषः स ब्रह्म वर्चस्येनैव सभां संभावितवटुः ब्रह्मर्षि गणो संजुष्टां मत्योरोचोतो मारिषः समिद्धामाहितं समिद्धमाहितं वह्निं वृत्वा परिशमोहनं परिस्तिर्यो समभर्षो समिद्भिराजुहद्दियः समिद्भिराजुहद्दियः श्रुत्याश्वमेधैर्जजोमानं उर्जितं बलिं भृगूनाम् उपोकल्पितैस्ततः जगामो तत्राखिलसारो संहृतो भरेण गां कम्पयन् पदे पदे त्वं नर्मोदायस्तट उत्तरे बलेर्जे रित्तीयस्ति भृगो कच्छो सङ्गकि त्वं नर्मोदायस्तटो उत्तरे बलेर्जे रित्तीयस्ति भृगो कच्छो सङ्गकि प्रवर्तयन्तो भृगवः क्रतोत्तमं व्याचक्षोत्तारादूति तारादुदितं यथारविं ते रित्तीयो यजमानः सदस्या हृतत्तिशो वामनतेजसा निपो सूर्यो कीलायति उतो वा विभावसु सनत्कुमारो अथो दिदीक्षया क्रतः इत्थं सशिष्येषु भृगुषु अनेकधा वितर्कमान् भगवान् स वामनः छत्रं स दण्डं स जलं कमुण्डुलं विवेशो बिभ्रत् हयमेधवाटं मौञ्जा मेखलया वीतम् उपोवीता जीनोत्तरं जटिलं वामनं विप्रं मया मानोबकं हरिं प्रविष्टं भिक्षो भृगवः स शिष्यास्ति सहाग्निभिः प्रत्यगृह्णन् समुत्थायो संक्षिप्ता तस्योतेयसा यजमानः प्रमोदितो दर्शनीयं मनोरमं रूपानुरूपावयवं तस्मा आसनम् आरहत् स्वागतेना अभिनन्दथ पादौ भगवतो बलिः स्वागतेना अभिनन्द्याथो पादौ भगवतो बलिः अवनिज्यार्चयामासो मुक्तसंज्ञं मनोरमं तत्पादशौचं जनो कलमसापहं सधर्मवित् मूर्धि अदधात् सुमङ्गलं यद्देवदेवो गिरीशश्चन्द्रो मौलिर्दधारमूर्धा परया च भक्त्या शिवलिर्वाचो स्वागतं ते नमस्तुभ्यं ब्रह्मन् किं करवाम ते ब्रह्मर्षीणां तपः साक्षात्मन्ये त्वार्जो वपुर्धरम् अद्यो न पावितं कुलम् अद्योशिष्ट क्रतुरयं यद् भवानागतो गृहाणो अद्याग्नयो मे सुहृता यथाविधि दियात्मजो तच्चरणावने जनै हतांहसो बार्भीर्यंचो भूरः तथा पुनीता तनुभिः पदैस्तव यच्चत्बटो वाञ्छोऽसि तत्प्रतीक्षो मे त्वम् अथीनं विप्रो सुतानुतर्कये गां काञ्चनं गुणो बध्याम् अमृष्टं
तथान्यम उपेयम उपेयम उतोवा विप्रकन्याम ग्रामानु समृद्धांस्तुरगानो गजानो वा रथांस्तथार्होत्तमो संप्रतिच्छो इति श्रीमद्भागवत जी महापुराणे परमहंस संहितायां वैयासिकाम् अष्टमस्कन्धे बलि वामनो संवादे अष्टादशो अध्यायः समाप्तः। अथो श्रीमद्भागवत जी महापुराणे परमहंस संहितायां वैयासिकाम् अष्टमस्कन्धे एकोनविंशोऽध्यायः प्रारम्भ शिशुवाच इति वैरोचेन वैरोच निर्वाक्यं धर्मयुक्तं स सुनृतं निशम्य भगवान् प्रीतः प्रतिनन्देदम् अवब्रीत्। श्री भगवान् वाच वचःस्तवैव तत् जनदेव सुनृतं कुलोचितं धर्मयुक्तं यशस्करं जसो प्रमाणं भृगवः संपराये पितामह कुलोवृद्धः प्रशान्तः न हि एतस्मिन् कुले कश्चित् निःशत्वः कृपणः पुमानो प्रत्याख्याता प्रतिश्रुत्यो जो वा जौ वा अदाता द्विजातये न सन्ति तीर्थे युधि चार्थिनार्थिता परान्मुखा जेतुम् मनस्वीन निप जुष्मत्कूले यदजसो सामलेन प्रह्लादो अभाति यथोडुपखे यतो जातो हिरण्याक्षरदनेक इमां महिं यतो यातो हिरण्याक्षरन् एक इमां महिं प्रतिवीरं दिग्विजयी नाविन्दतो गदायुधः जं विनिर्जितो कृच्छेण विष्णुः खोद्धारो आगतम आत्मनम जयिनम मेने तद्वीर्यम भूर्यनुस्मरन् निशम्मो तद्वधम भ्राता हिरण्यकशिपुः पुरा हन्तुम भ्रातृहनम क्रुद्धो जगाम निलयम हरिः त्वम् आयन्तम् समालक्ष्यो सुलोपानिम् कृतान्तवत् चिन्तयमासो कालज्ञो विष्णुर्माया विनम्बरः यतो यातु अहम् तत्रासो मित्तुः प्राणो भ्रीतामिवो ततो अहम् अश्रो हृदयम् प्रवेक्षामि परागदृशः एवं स निश्चित्तो रीपः शरीरम् अधावतो निर्विवेशे अशूरेन्द्र श्वासानीलान्तर्हितो सूक्ष्मदेहस्तत्प्राणरन्ध्रेण विविघ्नचेता स तन्निकेतं परिमिश्यो शून्यम् अपश्यमानः कुपीतो ननाद ख्यां दां दिशः खं विवोरानो समुद्रानो विष्णुं विचन्वन्न ददर्श वीरः अपश्यन् इति हुवाचो मयानुष्टमिदं जगत् अपश्यन् इति हुवाचो मयान्नु इष्टमिदं जगत् भ्रातृहा मे गतो नूनं यतो नावर्तते पुमानो वैरानुबन्धो एतावन् अमृतोरिहो देहिनां अज्ञानो प्रभवो मन्युरंहो मानो उपवृतः उपविंहित वैरानुबन्धो एतावान् अमृतोरिहो देहिनां अज्ञान प्रभावो मनुरहं मनु उपोबृंहितः पिता प्रह्लादो पुत्रस्ति तद्विद्यानो द्विजवत्सलः शाम आयुर्द्विजो लिङ्गेभ्यो देवेभ्यो अदात् स याचितः भावानाचरितानो भावानाचोरितानो धर्मान अस्थितो गृहो मेदिभिः ब्राह्मणैः पूर्वजैः शूरैरन्यैश्चोद्दामो कीर्तिभिः तस्मात्तत्तो महीमीषत् वृणे अहं वरदर्शवात् पदानि त्रीणि दैत्येन्दु सन्मितानि पदा मम तस्मात्तत्तो महीमीषत् वृणे अहं वरदर्शवात् पदानि त्रीणि दैत्येन्दु सन्मितानि पदा मम नान्यत्
ते कामाय राजन वदन्यात् जगदीश्वरात् नैनः प्राप्नोति वै विद्वानो यावद् अर्थो प्रतिग्रह शिवलिर्वाचो अहो ब्राह्मणो दयादो वाचस्ते वृद्धसन्मतः त्वं बालो बलिशमतिः स्वार्थं प्रत्यबूधो यथा मां वचोभि समारध्यो लोकानामेकमीश्वरं पदत्रयं वृणीते जो अबुद्धिमान दीपो दीपोदा दीपोदासुसं न पुमानो माम उपव्रज भूयो जाचितुमर्हति तस्माद् वृत्तिकरिं भूमिं वटु कामं प्रतिच्छमे शिववानवाचो जावन्तो विषयाः प्रेष्टा स्त्रीलक्ष्याम् अजितेन्द्रियं न शक्नुवन्ति ते सर्वे प्रतिपूरयितुं नृप स्त्रीभिः क्रमै रसन्तुष्टो दीपेनापि न पूर्यते नवो वर्षो समेते न सप्तो दीपपरिच्छया सप्तो दीपाधिपतयो नृपा वैन्यो गदादयुः अर्थैकामैर्गतानान्तं तृष्णया इति न सुश्रुतं यदृच्छयोपपन्नेन सन्तुष्टो वर्तते सुखं नासन्तुष्टो स्त्रीभिर्लोकै रजितात्मो उपासादितै पुंसो अयम संसितेर हेतुर असंतोषो अर्थो कामयो जद्रिच्छयोपपन्नेन संतोषो मुक्तये स्थिता जद्रिच्छा लाभः तुष्टस्य तेयो विप्रस्य वर्धति तत्प्रशम्यात् संतोषाद् अम्बोदम्बो सेवा शुश्रूक्षणी जद्रिच्छालाभतुष्टस्य तेयो विप्रस्य वर्धति तत्प्राशाम्याति जद्रिच्छालाभतुष्टस्य तेयो विप्रस्य वर्धति तत्प्रशाम्यति असंतोषाद अम्बो सेवा सुसुक्षणी जद्रिच्छा लाभ तुष्टस्य तेजो विप्रस्य वर्धते तत्प्रशाम्यति संतोषाद अम्बो सेवा सुसुक्षणी तस्मात् त्रीणि पदान्येव व्रीणे तत् वरदर्शवाद एतावत्त्वैव सिद्धो अहम् वित्तं यावत् प्रयोजनं श्रीसुकुवाच इत्युक्तः स हसन्याहो वाञ्छतः प्रतिगृह्यतां वामनायो महिं दातुं जग्राहो जलभाजनं विष्णुवीक्षां प्रदास्यन्तो मूषणा असुरेश्वरं जानन् चिकीर्षितं विष्णुः शिष्यं प्राहु विदाम्बरः शिशुक्रुवाच एषो वैरोचने साक्षात् भगवान् विष्णुरव्ययो कश्योपात् आदितेर्यातो देवानां कार्यो साधकः प्रतिश्रुतं त्वयि तस्मै जदनर्थं मजानता न साधु मन्ये दैत्यानां महानुपोगतो अनयो एशति स्थानो मैसर्यं श्रियं तेयो यशो श्रुतं दास्योति अच्छिद्दो सक्रायो माया मानोबक हरिः त्रिभिः क्रमैरिमां लोकानो विश्वकायः क्रमिष्यति सर्वस्वं विष्णवे दत्त्वा मूढवर्तिषे कथं क्रमोतो गां पादैकेन द्वितीयेन दिवं विभो खं च कायेन महता तार्तीयस्य कुतो गतिः निष्ठां ते नरके मन्ये हि अप्रोदातुः प्रतिश्रुतं प्रतिश्रुतस्य यो अनीशः प्रतिपादयितुं भवानो न तद्ज्ञानं प्रशंसन्ति येनो वृत्ति विपद्यते दानं यज्ञतपः कर्म लोके वृत्तिमतु यतः धर्मायो जससे अर्थायो कामायो सज्जनाय च
पंचदा विभोजन वित्तो मिहामुत्र चमोदति अत्रापि बहुवृश्चैर्गीतं श्रीनु मे असुरोत्तमं सत्यम ओमिति यत् प्रोक्त्यं यत् जन्नेतानृतं हि तत् अत्रापि बहुवृश्चैर्गीतं श्रीनु मे असुरोत्तमं सत्यम ओम इति यत् प्रोक्त्यं जन्नेति जन्नेत्याहं जन्नेत्यानृतं हि तत् सत्यम ओम इति यत् प्रोक्त्यं जन्नेत्याहानृतं हि तत् सत्यम पुष्पोफलं विद्यात्मो वृक्षस्य गीयते सत्यम पुष्पोफलं विद्यात् आत्मो वृक्षस्य गीयते वृक्षे अजीवति तन्न वृक्षे अजीवति तन्न सत् अनृतं मूलमात्मनः तद्यथा वृक्षो उन्मूलः शिष्यति उद्वर्तति अचिरात् शिष्यति उद्वर्तति अचिरात् एवं नष्टानृतः सद्यो आत्मा शिष्येन्न संशयुः परागरिक्तम् अपूर्णं वा अक्षरं यद् तदो तद् ओमिति परागो रिक्तम् अपूर्णं वा अक्षरं यत् तद् ओमिति तद्यत् किञ्चन्नोमिति ब्रूयात्तेन ऋच्यते वैपुमानो परागो रिक्तम् अपूर्णं वा अक्षरं यत् तद् ओमिति तद्यत् किञ्चो ओम इति ब्रूयात्तेन ऋच्येतो वैपुमानो भिक्षवे सर्वं ओङ्कुर्वन्नालं भिक्षवे सर्वं ओङ्कुर्वम् आलं नालं कमेन चात्मने अथैतत्पूर्णम् अभ्यात्मं यच्च नेति अनृतं वचः सर्वं नेत्यनृतं ब्रूयात् सदुष्कृतिः शशनोमृतः स्त्रीषु नर्मो विवाहे च वृत्त्यर्थो प्राणसङ्कटे गोब्राह्मणार्थे हिंसायां नानृतं सत् जुगुप्सितम् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां अष्टमस्कन्धे वामनचरिते एकोनविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां अष्टमस्कन्धे विंशोऽध्यायः प्रारम्भः शिशुकुवाच बलिरेवं गृहपतिः कुलाचार्येण भासितः तुषिं भूत्वा क्षणं राजन् उवाचावहित गुरुम् शिवलिर्वाच सत्यं भगवता प्रोक्तं धर्मो अयं गृहमेदिनां अर्थं कामं यशो वृत्तिं जो न बाधेत कर्हि चित् स चाहं वित्तो लोभेन प्रत्याचक्ष्ये कथं द्विजं पतिश्रुतो ददामि इति प्रह्लादि कृतवो यथा न हि असत्यात् परो धर्मो इति हुवाचो भूरियं सर्वं सोढुम् अलं मन्ये रीते अलीकपरं नरं नाहं बिभेमि निरयात् नाधन्यात् अशुकार्णवात् न स्थानोच्चाभणात् मृत्योर्यथा विप्रलम्भनात् यद्यद्धास्यति लोके अस्मिन् सम्परे त्वं धरादिकम् तस्योत्यागे निमित्तं किं विप्रो तुष्येद् न तेन चेत् यद्यत् धास्यति लोके अस्मिन् सम्परे त्वं धरादिकं तस्योत्यागे निमित्तं किं विप्रस्तुष्येत् न तेन चेत् श्रेयो कुर्वन्ति भूतानां साधवो दुस्तजासुभि पृथं शिवी प्रभीतयो दध्यं शिवी प्रभीतयुः को विकल्पो धरादिषु श्रेयो कुर्वन्ति
श्रेयो कुर्वन्ति भूतानां साधवो दुष्टयासुभिः दध्यं शिवी प्रभृतयोः को विकल्पो धरादिषु जैरीयं भुभुजे ब्रह्मन् जैरीयं जैरीयं भुभुजे ब्रह्मन् दैत्येन्द्रैरनिवर्तिभिः तेषां कालो अग्रसित् लोकान्न जसो अधिगतं भुवि सुलभा जुधि विपर्षे हि अनिवृत्ता स्तनुत्यायः न तथा तीर्थो आयाते श्रद्धया जे धनोत्यायः मनस्सीनः कारुणिकस्य शोभनं यद् अर्थिकामोपोन्नयने दुर्गतिः कूतः पुनर्ब्रह्मोविदां भवादृशां ततो बटोरस्य ददामि वाञ्छितं जयन्ति यज्ञं क्रोतुभिर्जमादृता भवन्तो अम्नायो विधानो को वीरा स एव विष्णोर्वरदो अस्तु वापरो दास्याम्यहमस्मै क्षितिमीप्सितां मुने यद्यपि असौ अधर्मेण मां बध्नीयात् अनागसं तथापि एनं न हिंसिष्ये भीतं ब्रह्मतनुं रिपुम् एषो वा उत्तमश्लोको न जिहासति यद्यशो हत्वा मैनं हरेर्यद्युद्धे सहितो निहोतो मया श्रीशुकुवाच एवम् अश्रद्धितं शिष्यमनादेशकरं गुरुः शशापो दैवप्रोहितः सत्यो सन्ध्यं मनस्सिनं धीरं पण्डितमन्यज्ञो स्तब्धो अश्यस्मद् उपेक्षया मच्छासनातीगो जस्त्वम् अचिरात् भ्रशसे श्रियः एवं सप्तः स गुरुणा सत्यात्म चालितो महान् वामनायो ददौ वेनाम् अर्चित्वोदकपूर्वकम् एवं सप्तः स गुरुणा सत्यात्म चलितो महान् वामनायो ददौ वेनाम् अर्चित्वोदकपूर्वकम् विन्ध्यावलिस्तदागत्तु पत्नी जालुकोमालिनी अनिन्ये कलशं हैमम् अवनेजन्नपां भृतं जजमानः स्वयं तस्सो श्रीमत्पादजुगं मुदा अवनिज्यावहनमूर्धि तदपो विश्वपावनि जदाहो सूर्येन्द्रो दिवी देवो देवतागणः गन्धर्वविद्वाधरो सिद्धोच्चारणः तत्कर्मो सर्वे ओपि गृणन्तो आर्जवं प्रश्नो वर्षैर्बभ्रिशुर्मुदान्वितः नेदुर्मुहुर्दुन्दुवयोः सहस्रशो गन्धर्वो किङ्पूरुषकिङ्करा जज्ञुः मनसि न अनेन क्रीतं दुष्करं विद्यान् अदाद् यत् अद्रीपवे जगत्त्रयं तद्वामनं रूपं वर्धताद्भूतं हरिरनन्तस्य गुणत्रयात्मकं भू खं दिशो दौर्विवरः पयोधरस्तिर्यक् देवता ऋषयो जदासतो काये बलिः स्तस्यो महाविभूतिः सऋत्तिगाचार्यो सदस्य एतत् ददर्श विश्वं त्रिगुणं गुणात्मके भूतेन्द्रियार्थाशयो जीवो युक्तं रसाम् अचष्टाङ्घ्री तले अथो पादयोर्महिं महिद्रानो पुरुषस्सो जङ्घयोः पतत्रीण जानुनि विश्वमूर्ते उर्वोर्गणं मारुतो मिन्द्रोषेणः सन्ध्यां विभोर्वाससि गुह्यं वैक्षत् प्रजापतिन जगने आत्मोमुख्यान नाभ्यां नवः कुक्षिषु सप्तो सिन्धून उरुक्रमश उरसि चर्ममालं आहृदाङ्गो धर्मं स्तनयोर्
मुरारिर्रीतांच सत्यंच मनस्यथेन्दुं श्रियंच वक्षोषि अरविंदो अरविंदहस्तां कंठे श्रियंच वक्षोषि अरविंदो हस्तां कंठे च सामने समस्तरीफानो इंद्रो प्रधानां इंद्रो प्रधानानम अमरानो इंद्रो प्रधानान अमरानो भुवि भुवि भुजुसे भुजु भुजु इंद्रो प्रधानानो अमरानो भुजेषु इंद्रो प्रधानानो अमरानो भुजेषु तत्कर्णयोः ककुः दौश्च मूर्धि केशेषु मेघानो शशनो शशानो नासिकायां अक्नश्च सूर्यं वदने च वह्निं वान्याञ्च छन्द्यांसि छन्दांसि वान्याञ्च छन्द्यांसि रसे जलेशं भ्रुवोर्निषेधञ्च विरिञ्च पक्षोषु वान्याञ्च छन्द्यांसि रसे जलेशं भ्रुवोर्निषेधञ्च विरिञ्च पक्षसु अहश्च रात्रिंच परश्च पुंसो मन्युं ललाटे अधर एव लोव स्पर्शे च कामं नृपो ऋतुसाम्बो पृष्ठे त्वधर्मं क्रमो क्रमोनेषु यज्ञं छयासु मृत्युं हसिते च मायां तनु रुहेषु औषधी जातयश्च नदीश्च नदीश्च नाडीषु शीलानखेषु बुद्ध्यावजं देवो गणां ऋषिंश्च प्राणेषु गात्रे स्थिरजङ्गमानि सर्वाणि भूतानि ददर्शवीरः सर्वात्मनिदं भुवनं निरीक्षो सर्वे असुराः कश्मलं आपुरंगो सुदर्शनं चक्रम असज्जते यो धनुश्च सारंगं स्तनयत्नु घोषं पज्जन्य घोष जलज पाजन्य कौमादकी विष्णु गदा तरश्यनी विद्याधरो अशी शतश्चंद्रो युक्त स्तूर्ण उत्तमौ अक्षयो सायकौ च सुनंद मुक्षा उपतस्तूरीश्वं पार्षद मुक्षः सलोकपालः स्फुरत् किरीटांगद मीनो कुंडल शिवस्सो रत्नो रत्नोत्तमी मेखलांबरी मधुव्रतो स्रग वनमालया वृतो रराजो राजन भगवान अनुक्रमः खीतिम पदैकेन बलेर विचक्रमेन वह शरीरेन दिशाश्च बाहुवी पदम द्वितीयं क्रमतः स्त्रिविष्टं न वै तृतीयायो तदीयम् अनुपि उरुक्रमशाङ्घ्री उपर्योपर्योथो उरुक्रमशाङ्घ्री उपर्योपर्योथो युथो महोर्जनाभ्यां तपसोः परं गतः उरुक्रमशाङ्घ्री उपर्योपरि अथो महोर्जनाभ्यां तपसो परं गतः इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिकायां अष्टमस्कन्धे विंशो अध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिकायां अष्टमस्कन्धे एकोविंशोऽध्याय प्रारंभ शिशुकुवाच सत्यं समीक्षाब्जो भवो नखेन्द्रुभिर्हतो स्वधामोद्युती आवृतो अवज्ञात् मरीचिमिश्रा ऋषयो बृहद्व्रतः सनन्दाद्या नरदेव योगिनः देवोपो देवा नियमा जमानु जमान्नीतास्तर्कोति हासांगो पुराणसंहिता वेदोपवेदा नियमा यमान्नीतास्तर्केतिहासाङ्गो पुराणसंहिता जे चापरि योगो समीरो दीपितो ज्ञानग्निना रन्दितकर्मकल्मषः बवन्दीरे यत्स्मरणानुभावतः स्वयंभुवं धामो गता अकर्मकं तथाङ्ग्रही
प्रणोमीतायो वृष्णोरुपाहरत् पद्मो भवो अर्हनो उदकं समर्चो भक्त्याभ्यों मृगात् शुचिस्वा जन्नाभि पंके रुहो संभवः स्वयं धातुः कमंडुल कमंडुल जलं धातुः कमंडुलु जलं तदुरुक्रमश्च पदावनीय पवित्रोत्तया नरेन्द्रो सर्धुन्यो सर्धुनि सर्धुन्यो भुन्यभोसि सर्धुन्यो भुन् सर्धुन्यो भुन्यभोसि सा पतति निमाष्टि लोकत्रयं भगवतो विशदेव कीर्तिः ब्रह्मादयो ब्रह्मादयो लोकनाथः सनाथायु समादृतः सानुगा बलिम् आयोहुर्संक्षिप्तात्मविभूतये तयै समर्हनै स्रग्भिर्दिव्यो गन्ध्यानुलेपनै धूपैर्दीपै सुरभिभिर्लायाक्षतो फलोत्करै जवस्तवनैर्जयो शब्दश्च तद्बीर्जं महिमाङ्कितै नित्यो बादित्रो गीतश्च शङ्खोदुन्दुभिर्निशनै जम्बोवान् निक्षो राजस्तु भैरीशब्दैर्मनूयवः विजयं दिक्षु सर्वासु महोत्सवम् अघोषयत् महिं सर्वां हृतादृष्टा त्रिपदोव्याजोजचय्या महिं सर्वां हृतादृष्टा त्रिपदोव्याजोजचय्या ऊचुः सर्भर्तुरसुरः स्वभर्तुरसुरः दीक्षितस्या अति अमर्षितः न वा अयं ब्रह्मबन्धुर्विष्णुर्मायाविनम्बरः द्विजोरूपपतिच्छन्नो देवो कार्यं चिकीर्षति अनेन जाचमानेन शक्रुणा बटुरूपिणा सर्वस्वं नो हृतं भर्तुर्न्यस्तदण्डश्च बर्हिषि अनेन जाचमानेन शत्रुणा बटुरूपिणा सर्वस्वं नो हृतं भर्तुर्न्यस्तदण्डश्च बर्हिषि सत्त्वव्रतस्य सततं दीक्षितस्य विशेषतः नान्रीतं भाषितुं सख्यं ब्रह्मणस्य दयावतः तस्माद् अशो बधु धर्मो भर्तुः शुश्रूषणञ्च न इत्वायुधानि आयुधानि जगृहुर्बलिरनुचरासुरः ते सर्वे वामनं हन्तुं सुलोपत्रिशपानयोः अनिच्छतो बलिर्राजन् पद्रावन् जातमन्नवः तानो अभिद्रवत दृष्ट्वा दीतिजानीकोपाननिपो प्रहस्यानुचरा विष्णुः प्रत्यषेधन् उदायुधः नन्दः सुनन्द अथो जयो विजयोः प्रबलबलः कुमुदः कुमुदाक्षश्च विश्वक्षेनः पतत्रिराट् जयन्तः श्रुतदेवस्य पुष्पोदन्तो अथो सात्ततः सर्वे नागायूतप्राणास् चमुस्ते जघ्नोरासुरिः हनुमानानो सकानो दृष्ट्वा पुरुषानुचरैर्बलिः परयामासु संरध्यानो काव्योशापानुस्मरन् हे विप्रोचिते हे राहो हे नेमे श्रूयताम्बचः मा युद्धतो निवर्तध्यं नः कालो अयम् अर्थकृत् ज प्रभुः सर्वभूतानां दुःखो सुखोपपत्तये त्वं नातिवर्तितुं दैत्यः पौरुषैरीश्वरः पुमान् जो न भवायो प्रागासीद् अभवायो दिवौकसां स एव भगवान् अद्य वर्तते तद्विपर्ययं बलेन सचिवैर्बुद्ध्या दुर्गो
मंत्रौषधादिभिः शामादिभिरुपायश्च कालं नात्येति वैयनः भवद्भिर्निर्जिता हि एते बहुशो अनुचरः हरिः भवद्भिर्निर्जिता हि एते बहुशो अनुचरा हरिः दैवेनध्वैस्त एवाद्यो जुधि जित्वा नदन्ति न एतानो वयं विजेष्वामो यदि दैवं प्रसीदति तस्मात्कालं प्रतीक्षाध्वं जो न अर्थो अर्थत्वाय कल्पते शिशुकुवाचो पत्युर्निगदितं श्रुत्या दैत्योदानवयूथपः रसां निर्विविशूराजन् विष्णुपार्श्वोदताडितः अथो तार्खोश्यूतो गत्या विराटो प्रभुश्चिकित्सितं बबन्धो वरुणैपाशैर्बलिं श्रुत्ते अहनिक्रतौ हाहाकारो महान् आसीद् द्रोदस्यो सर्वतो दिशं गृह्यो माने असूरपतो विष्णुना प्रभो विष्णुना त्वं बद्धं वारुणैपाशैर्भगवानाहो वामनः नष्टश्रियं स्थिरोप्रज्ञं मुदारोजसं नृप पदानि त्रीणि दत्यानि भूमेर्मह्यं तयासुरो दाभ्यां क्रांता मही सर्वा तृतीयम् उपकल्पयो जावत् तपति असौ गोभिर्जावत् तिन्दु सहोडुभिः जावद् वर्षति पज्जन्यस्तावति भुरियं तवो पादैकेन मया क्रांतो भूर्लोकः खं दिशस्तनः सर्लोकस्ते द्वितीयेन पश्यतस्ते समात्मना प्रतिश्रुतम् अदातुस्ते निरये वासो ईश्वते विश्वत्वं निरयं तस्मात् गुरुना चानुमोदितः वृथा मनोरथस्तस्य दूरः सर्गः पतति अधः प्रतिश्रुतस्वादानेन जो अर्थीन विप्रलम्बति प्रतिलब्धो ददामि इति तयाहं चाड्डो मानिना तद्बालिको फलं भुङ्क्षो निरयं कतिचित् समः इति श्रीमद्भागवतं महाभारत परमहंससंहितायां वैयासिक्षाम् अष्टमस्कन्दे बलि निग्रहो नाम एको विंशो अध्यायः समाप्तः। अथो श्रीमद्भागवतं महाभारत परमहंससंहितायां वैयासिक्षाम् अष्टमस्कन्दे द्वाविंशो अध्यायः प्रारम्भः। शिशुकुवाच एवं विप्रकृतो राजन् बलिर्भगवता सूरः विद्यमानो अपि अभिन्यात्मा प्रत्याहाविक्लवं वच। श्रीबलिर्वाच जदुत्तमश्लोको भवानो ममेरितं वचो व्यालिकं शूरवर्जमन्नति करोमि नृतं तन्नो भवेत् प्रलम्भनं पदं तृतीयं कुरु सृष्णिर्मे नीयं विभेमि नाहं निरयात् पदच्युतो न पाशो बन्ध्यात् व्याशनात् दुरत्तयात् नैवार्थोकृच्छाद् भवतु विनिग्रहाद् जदासुवादात् भृशमुद्दिजे यथा बिभेमि नाहं निरयात् पदच्युतो न पाशो बन्ध्याद् व्यासनात् दुरात्तयात् नैवातो कृच्छात् भवतु विनिग्रहात् असाधुवादात् भृशम् उद्दिजे यथा पुंसां श्राग्गो तमं मन्ये दण्ड्यम् अर्होत्तमार्पितम् जं न माता पिता भ्राता सुहृदश्चादि सन्ति त्वं नूनम् असुराणां न परक्षो परमो गुरुः त्वं नूनम् असुराणां न परक्षो परमो गुरुः जो नो अनेको मदान्ध्यानं
विभ्रंशं चक्षुरादिशत् यस्मिन् वैरानुबन्धेन बूढ़ेन विबुधेतया बहवो लेभिरे सिद्धिं जामु हैकान्तयोगिनः तेनाहं निगृहीतो अस्मि भवता भूरिकर्मिणा बद्यश्चो वारुणैः पाशैर्नात्रो बीडेन च व्यथे पितामह मे भवदीय सन्मतः प्रह्लादो आविष्कृतो साधुवादः भवद्विपक्षेण विचित्रो वैशेषं सम्प्रापितस्तत् परमः सपित्रा किमात्मो नानेन किम् आत्मनानेन जहाति जो अन्तः किं ऋकत्वहारै सज्जनाक्षदस्युभिः किं जयाया संकृति संसति हेतु भूतया मर्तस्यो किं जायया संसति हेतु भूतया मर्तस्यो गेहै किं किम् इहायुषो वयः इत्थं स निश्चित्तो पितामह महानो अगाध अगाध अबोधो भवतः पादपद्मं ध्रुवं प्रपेदेहि अकुतो भयं जनानो भीतः सपक्षो क्षपणस्यो सत्यम् ध्रुवं प्रपेदेहि अकुतो भयं जनाद् भीतः सपक्षो क्षपणस्यो सत्यम् अथ अहम् ओपि आत्मो रीपः स्तवान्तिकं दैवेन नितः प्रसोहं त्याजितोऽस्त्री इदं कृतान्तान्तिको वर्ति जीवितं जया अध्रुवं स्तब्धो मतिर्न बुद्धते शिशुकुवाच तस्येत्थं भाषो मानस्यो प्रह्लादो भगवत्प्रियः आजुगामो कुरुश्रेष्ठो राकापतिरिवोत्थितः त्वमिन्द्रो शेनः स पितामहं श्रिया विराजमानं नलिनायोतिक्षणं प्रांशुं विसंज्ञाम्बर अञ्जनतीशत् त्वम् इन्द्रो शेनः स पितामहं श्रिया विराजमानं नलिनायोतिक्षणं प्रांशुं विसंज्ञाम्बरम् अञ्जनतीशम् प्रलम्बबाहुं सुभगं समक्षतो शिशुवाचो तस्येत्थं भाषमानस्यो प्रह्लादो भगवत्प्रियः आजुगाम कुरुश्रेष्ठो राकापोतिरिवोत्थितः त्वमिन्द्रो शेनः स पितामहं श्रिया विराजमानं नलिनायोतिक्षणं प्रांशुं विसंज्ञाम्बरम् अञ्जनतीशम् प्रलम्ब बाहुं सुभगं समैक्षतो तस्मै बलि वारुणपाशुयन्त्रितः समर्हनं नोपो जहारपूर्ववत् ननामो मूर्धाश्रु विलोलो लोचनः सबीळो नीचीनो मुखो बभूवः स यत्रो हासीनम् उदीक्षो शतपतिं हरिं सुनन्दादि अनुगैरुपासीतम् उपेत्तो भूमौ शिरसा महामना ननामो मूर्धा पुलकाश्रु विक्लवः श्रीप्रह्लादुवाच तयैव दत्यं पदैन्द्रम् उर्जितं ह्रीतं तदेव अद्यो तथैव सोवनं मन्ये महान् अस्सु कृतो हि अनुग्रहो विभ्रंशितो यश्रियः आत्ममोहनात् जया हि विद्यानोऽभिमुह्यते यत्तत्को विचष्टे गतिमात्मनो यथा तस्मै नमस्ते जगदीश्वरायो वै नारायणायाखिलोकसाक्षिणे श्रीशुकवाच तस्यानुशृण्णतु राजन् प्रह्लादस्य कृताञ्जलिः हिरण्यगर्भो भगवानुवाचो मधुसूदनं वद्यं भिक्षोपतिं साध्वि तत्पति भयविह्वला पाञ्जलिः प्रणोतोपेन्द्रं भवासि अवङ्मुखी निप श्री बिन्धावली उवाच क्रीडार्थम् आत्मन श्री बिन्धावली उवाच क्रीडार्थम् आत्मनो इदं त्रिजगत्क्रीतं ते स्वाम्यन्तु तत्रो कुधियो अपरो ईशो कुर्युः
कर्तुहु प्रभो प्रभोस्तव किमश्यतो आवहन्ति त्यक्तो ह्रियः तद्बरु स्वर्बरोर्पितो कर्तिवादः श्री वृंदावली वाचु किरार्थो आत्मन इदं त्रिजगत् कृतं ते सम्यन्तु तत्रो कुधियो अपरो ईशो कुर्यु कर्तुः प्रभवस्तव किमाश्यतो आवहन्ति त्यक्तो ह्रियः स्वाद तद्बरो पीतो कर्तिवादः श्री ब्रह्म उवाचो श्री ब्रह्म वाचो श्री ब्रह्म वाचो भूतो भावनो भूतेशो देवदेव जगद्मयो मुञ्चैनं हृतो सर्वस्यं नायम अर्हति निग्रहं कृष्णाति अनेन दत्या भूर्लोकः कर्मार्जिताश्च ये निवेदितञ्च सर्वस्वात्मा विक्लवया धिया यत्पादयोरसौठधि सलीलं प्रदायो दुर्वाङ्कुरैरपि विधाय सोतिं सपर्यां ओपि ओपि उत्तमां गतिमसौ भजति त्रिलोकीं दशानो दश्वानो विक्लवमनः कथम् आत्मिच्छेत् ओपि ओपि उत्तमां गतिमसौ भजति त्रिलोकीं दशानो विक्लवमनः कथम् आत्मिच्छेत् श्री भगवान् वाचो ब्रह्मन् जम् अनुगृह्णामि तद्विशो विदुनोमि अहम् जन्मदः पुरुषस्तब्धलोकं मां च अवमन्नति यदा कदाचित् जीवात् यदा कदाचित् जीवात्मा संग्रहत् संग्रहत् निजकर्मभिः नानाजनेषु जनेषु अनेषु अयं पौरुषीं गतिमाव्रजेत् जन्म कर्म वयोरूपो विद्वैसर्जो धनादिभिः जन्म कर्म वयोरूपो विद्वैसर्जो धनादिभिः यद्यस्सो यद्यस्सो न भवेत् स्तम्भो तत्रायं मदनो गृहो मानः स्तम्भो निमित्तानां जन्मादीनां समन्ततः सर्वश्रियोः प्रतिपानं हन्तो मुह्येन्न मुह्येत्न मत्परः एषो दानवदैत्यानाम् अग्रणी कीर्तिवर्धनः अजयाम् मायाम् एषो दानवदैत्यानाम् अग्रणी कीर्तिवर्धनः अजयिषित् अजयाम् मायाम् छिदन्नोऽपि न मुह्यति क्षीणरिकतश्चुतो क्षीणरिकतश्च्युतोस्थानात् क्षिप्तो बद्धश्च शत्रुभिः क्षीणरिकतश्च्युतोस्थानात् क्षिप्तो बद्धश्च शत्रुभिः ज्ञातिभिश्च परित्यागो जातो नानु यापितः गुरुणा भत्सितो शप्तो जहौ सत्यं न सुव्रतः छलै रोक्तो मया धर्म नायं त्यजति सत्त्ववाक् एष मे प्रापितः स्थानं दुष्प्रापम् अमरैरपि सावर्णेरन्तरस्वायं भवितेन्द्रो मदाश्रयुः तावत् सुतलम् अध्यास्तं विश्वकर्म विनिर्मितं यद् आदयो वेदयश्च क्रमः स्तन्दा पराभवः नोपोसर्गा नोपोसर्गा निवोसतां सम्भवन्ति ममेक्षया इन्द्रसेनो महाराजो जाहि भो भद्रमस्तु ते शुतलं स गिर्भिः स्वर्गीभिः पार्थं ज्ञातिभिः परिवारितः न त्वम् अभि भविष्यन्ति लोकेशः किमुता परे तच्छासनातीगानो दैत्यांश्चक्रं मे शोदयिष्यति रक्षिष्ये सर्वतो अहं त्वं सानुगं सपरिच्छदं सदा सन्निहितं वीरो तत्रो मां द्रक्षते भवान् तत्रो दानवो दैत्यानां संज्ञाते भावो आसुरः दृष्टा मदनुभावं वै शब्दो कुण्ठो विनक्षति इति श्रीमद्भागवत महापुराण परमहंससंहितायां वैयासिक्षाम् अष्टमस्कन्धे बलिमक्षणं नाम दा विंशोऽध्यायः समाप्तः।
अथो श्रीमद्भागवत महापुर परमहंस संहितायां वैयासिकां अथो श्रीमद्भागवत महापुर परमहंस संहितायां वैयासिकां अष्टमस्कन्धे त्रयोविंशोऽध्यायो प्रारम्भः श्रीसुकुवाच इक्तुक्तवन्तं पुरुषं पुरातनं महानुभावो अखिलो साधुसन्मतः बद्ध्याञ्जलिर्वस्पो कलाकुलेक्षणो भक्ति उत्कलो गदगदया गिराबुभृत् शिवलिर्वाच अहो प्रणामाय कृतः समुद्यमः प्रपन्न भक्तार्थविधो समाहितः जल्लोकपालैस्तदनुग्रहो अमरैरलब्धो पूर्वो अपोषधि असूरे अर्पितः शिशुकुवाचो इत्युक्ता हरिं मानत्यो ब्राह्मणं सभवं ततो विवेशसुतलं प्रीतो बलिर्मुक्तो सहासुरै एवं इन्द्रियो भगवान् प्रत्यानीय त्रिविष्टपं पुरयित्वा अदिते कामं माशाशत् सकलं जगत् लब्धो प्रसादं निर्मुक्तं पौत्रं वंशधरं बलिं निशम्य भक्तिप्रवणः प्रह्लादमिवम् इदम् अवब्रीत् प्रह्लाद उवाच नेमं विरिञ्चो लभते प्रसादं न श्रीर् न सर्वो किमुता परे अन्ये जन्नो असुरानाम् ओषी दुर्गपालो विश्वाभिबन्धैरभिबन्धिताङ्घ्रि यत्पादपद्ममकरन्दो निषेवनेन ब्रह्मादयोः शरणदास्नुवते विभूतिः कस्मादयं कुश्रितयोः खलजोनयोस्ति दक्षिणदृष्टिपदवीं भवतुः प्रणीता चित्रं तवेहितमहो अमितजोगो मायालीला विसृष्टभुवनस्सो विषादरस्य सर्वात्मनः समदृशो विषमः स्वभावभक्तो प्रियो यदि जदसि कल्पोतरुस्वभावः श्रीभगवान् वाच वत्सो प्रह्लादभद्रं ते प्रजाहि सुतलालयं मोदमानो स्वपौत्रेण ज्ञातिनां सुखमावह श्रीभगवान् वाच वत्सो प्रह्लादभद्रं ते प्रजाहि सुतलालयं मोदमानः स्वपौत्रेण ज्ञातिनं सुखमावह नित्यं द्रष्टासि मां तत्रो गदापनिम् अवस्थितं मद्दर्शन महाल्लादहस्तो कर्म निबन्धनः शिशुकुवाचो आज्ञां भगवतो राजन् प्रह्लादो बलिनाशहो बाणम् इति अमलं प्राज्ञो मूर्धि आधायो कृताञ्जलिः परिक्राम्यादिपुरुषं सर्वासूरोचमोपतिः प्रणतोस्तदनुज्ञातो प्रविवेशो महाबिलम् अथाओशनसं राजन् हरिर्नारायणो अन्तिके आसीनं ऋत्विजां मध्ये सदसि ब्रह्मवादिनं ब्रह्मन् सन्तोनु शिष्यश्च कर्म छिद्रं वितन्वतुः जत्वात् कर्मसु वैषम्यं ब्रह्मदृष्टं समं भवेत् शिशुक्रुवाचो कुतस्त्वाद् कर्म वैषम्यं जस्व कर्मेश्वरो भवान् यज्ञेश यज्ञपुरुषः सर्वभावेन पूजितः मन्ततः स्तन्त्रतः छिद्रं देशकालार्हो वस्तुतः सर्वं करोति निश्छिद्रम् अनुसङ्कीर्तनं तव तथापि वदतु होमं करिष्यामि अनुशासनम् एतत् श्रेयः परं पुंसां यत् तवाज्ञा अनुपालनं शिशुकुवाच प्रतिनन्दो हरेराज्ञामुसना भगवानिति यज्ञच्छिद्रं समाधत्तु बलेर्विप्रशिविशहो एवं बलेर्महिं राजन् भीक्षित्वा वामनो हरिः ददौ भात्रे महेन्द्रायो त्रिदिवं यत्परिहृतम् प्रजापतिर्पतिर्ब्रह्मा देवर्षि पितृभूमिपै दक्षो भृग्वाङ्वीरो भुग्
दक्षो भृग्वान् वीरो मुक्षै कुमारेन भवेन च कश्यपश्चादिते पृथ्वी सर्वभूत भावय च लोकानायं लोकपालानं अकरोत् वामनं पतिं वेदानां सर्वो देवानां धर्मस्यो यशसः श्रियः मंगलानां व्रतानां च कल्पं सर्गापवर्गयोः उपेन्द्रं कल्पयाञ्चक्रे पतिं सर्वो विभूतये तदा सर्वाणि भूतानि भृशं मुमुदीरे निप ततस्त इन्द्रपुरस्कृत्रो देवजानेन वामनं लोकोपालैर्दिवं निन्ये ब्रह्मणा चानुमोदितः प्राप्तोऽतिभुवनं चेन्द्रो उपेन्द्रो भुजपालितः श्रिया परमया जुष्टो मुमुदे गतसादशो ब्रह्मा सर्वो कुमारश्चो भृग्वाद्वा मुनयो निप पितरः सर्वभूतानि सिद्धा वैमानिकाश्च ये सुमहत्कर्म तद्विष्णोर्गायन्तः परमद्भुतं धिष्णानि शानि ते जगमोरदितिञ्च सशंसिरे सर्वमेतद्मयाख्यातं भवतो कुलनन्दन उरुक्रमस्य चरितं क्षत्रीणाम् अमघोमो अघमोचनं पारं महिम्नो उरुविक्रमतु गृह्णानो य पार्थिवानि विममे स रजांसि मात्यः किं जायमान उतो यातो उपैति मर्तो इत्याहो मन्तो दिगृषिः पुरुषस्य जस्य ज इदं देवदेवस्य हरेरद्भुतकर्मणः अवतारानुचरितं श्रेण्यं याति परमां गतिं क्रियमाणे कर्मणीदं दैवे पित्रे अथो मानुषे यत्रो यत्रानुकित्तेत सुकृतं विदुः इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां अष्टमे स्कन्दे बोली वामो न चरित नाम त्रयोविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां अष्टम स्कन्दे चतुर्विंशोऽध्यायः प्रारम्भः श्रीराजोवाच भगवान् श्रोतुमिच्छामि हरेरद्भुतकर्मणः अवतारो कथामाद्यं माया मत्सो विडम्बनं जदर्थं मदधाद्रूपं जदर्थम् अदधाद्रूपं मत्सं लोकजुगुप्सितं तमः प्रकृतिदुर्मर्शं कर्मगस्थो इवेश्वरः तन्नो भगवान् सर्वं यथावद् वक्तुम् अर्हसि उत्तमश्लोकचरितं सर्वलोकसुगावहं श्रीसुतो वाच इत्युक्तो विष्णुरातेन भगवान् भद्रायणिः उवाचो चरितं विष्णोर्मत्स्वरूपेण यत्कृतं श्रीसुकवाचो गो विप्रो शूरो साधूनां छन्दसामोऽपि चेश्वरः रक्षामिच्छं स्तनुर्धत्ते धर्मास्वार्थस्य चैव हि उच्चावचिषु भूतेषु चरन् वायुरिवेश्वरः नोच्चावचत्वं भजति निर्गुणत्वात् धियो गुणै आसीद अतितो कल्पान्ते ब्रह्मो नैमित्तिको लयो समुद्रोपोप्लुतोस्तास्तत्रो लोकाभुरादयो निपो कालेन अगत निद्रश्च धातुः शीशैशोर्बलि मुखतो निश्चितानो वेदानो हयग्रीवो अन्तिके अहरत् ज्ञात्या तद्दानवेन्द्रस्य हयग्रीवस्य चेष्टितं दधारो सफरीरूपं भगवान् हरिरीश्वरः तत्रो राजो ऋषिः कश्चिन्नाम्ना सत्यव्रतो महानो नारायणो परो अत्तपत्तपः स सलिलासनः जो असौ अस्मिन् महाकल्पे तनयोः स विवस्वतः साध्वदेव इति ख्यातो मनुत्ते हरिणा अर्पितः एकदा क्रीतमालायं कुर्वतो जलतर्पणं जलस्याञ्जलि उदके कदा काचित् सफर्य एकाभ्योपद्यत
सत्यव्रतो अंजलि गतां सहोतोयेन भारत उत्ससर्जो नदीत्वये सफरीं दविरेश्वरः तमाहो साति करुणं महाकारुणिकं निपं जादोभ्यो ज्ञाति घातिभ्यो दीनामां दीनवत्सल कथं विसृज्यसि राजन् भीतामस्मिन् सरिज्जले त्वम् आत्मनो अनुग्रहार्थं प्रीत्वा मत्सो वपुर्धरम् अजानन् अजाननो रक्षणार्थाय सपर्यास मनोदधि तस्यादिनतरं वाक्यम् आश्रुतो स महापतिः कलश्याप्सु निधायैनां दयालुर्निन्य आश्रमं सातु तत्रैकरात्रेण वर्धमानकमण्डलै कमण्डलौ सातु तत्रैकरात्रेण वर्धमानकमण्डलौ अलभ्यात्मावकाशं वा इदमाहो महीपतिं नाहं कमण्डला कमण्डलौ अस्मिन् कृच्छं वस्तुमथोत् वस्तुम् अथो उत्साहे कल्पो यौकं कल्पो औकः सुविपुलं नाहं कमण्डुलौ अस्मिन् कृच्छं वस्तुमथो उत्साहे कल्पो औकः सुविपुलं यत्राहं निवसे सुखं स एनां ततो आदायो नाध्याद्दौदञ्च नोदके स एनां ततो आदायो नाध्याद्दौदञ्च नोदके तत्रोक्षिप्ता मुहूर्तेन हस्तत्रयम् अवर्धत न म एतदलं राजन् सुखं वस्तुम् उदञ्चनम् पृथु देहि पदं मह्यं यत्त्वा अहं शरणं गता ततो आदायो सा राज्ञा क्षिप्ता राजन् सरोवरे तदावृत्वात्मना स्वयं महामीनो अन्नवर्धत एतन्मे षष्टये राजन् उदकं सलिलौकसः निदेहि रक्षाजोगेन हृदे माम् अभिदासिनि इत्युक्तः स अनयत् मत्स्यं तत्रो तत्रा विदासिनि जलाशये सन्मीतं त्वं समुद्रे प्रक्षिपच्छसं क्षिप्पो मानः स्तमाहेदं क्षिप्पो मानः स्तम् आहेदम् इहो मां मकरादयुः अदन्ति अतिबला वीरो मां नोत्स्रष्टुमर्हसि क्षिप्पो मानः स्तमाहेदम् इह मां मकरादयुः अदन्ति अतिबला वीरो मां नोत्स्रष्टुम् अर्हसि एवं विमोहितस्तेन वदता एवं विमोहितस्तेन वदता बल्गुभारतीं तमाहो को भवान् अस्मान् मत्स्वरूपेण मोहयन् नैवं बीर्जो जलचरो दृष्टो अस्माभिः श्रुतो ओपि वा जो भवानो योजनो शतम् अहन्याभिव्यानसे सरः नैवं बीर्जो जलचरो दृष्टो अस्माभिः श्रुतो ओपि वा जो भवानो यजनो शतम् अहन्याभिर्व्यानसे सरः नूनं त्वं भगवान् साक्षात् हरिनारायण अव्ययो अनुग्रहाय भूतानां धत्से रूपं जलौकसां नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्पयेश्वरः नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्पयेश्वर भक्तानां न प्रपन्यानां मुख्यज्ञात्मोगतिर्विभो सर्वे लीलावतारस्ते भूतानां भूतिहेतवः ज्ञातु इच्छामि अदो रूपं जदर्थं भवता धृतं न ते अरविन्दाक्षो पदोपसर्वनं मृषा भवेत् सर्वश्रुहीत् प्रियात्मनः
यथेतरीशां पृथुगात्मनं सताम अदि सताम अदि श्रीतु नाते अरविंद्वाक्षो नाते अरविंद्वाक्षो पदोपसर्पणं मृषा भवेत सर्वसुहित प्रियात्मनः यथेतरीशां पृथुगात्मनं सताम अदिदृशो यद्वपुरद्भुतं हिना श्रीसुकुवाच इति ब्रुवाणं नृपतिं जगत्पतिः सत्यव्रतं मत्सो वपुर्जुगक्षये विहर्तु कामः प्रलयार्नवी अवब्रीच्चिकित्सूर्यकान्तजनप्रियः प्रियं श्रीभगवानुवाच सप्तमी अद्योतनाद् ऊर्ध्वो महन्ये अतो श्री भगवान वाच सप्तमी अद्योतनाद् ऊर्ध्वो महन्ये तदरविंदम निमंक्षति अप्पयां वधौ निमक्षति अप्पयां वधौ त्रैलक्ष्यं भूर्भुवादिकं श्री भगवान वाच सप्तमी अद्योतनाद् ऊर्ध्वो महन्ये तदरविंदम निमंक्षति अप्पयां वधौ स्त्रैलक्ष्यं भूर्भुवादिकं त्रिलोक्यां लीयमानायं संवर्तां वसी वै तदा उपस्थास्यति नौ काचित् विशाला त्वं महीरिता त्वं तावद् औषधि सर्वा बीजानि उच्चावचानि च सप्तर्षिभिः परिवृतः सर्वोषत्वोपबिम्बितः आरुज्य बृहतिं नावं विचरिष्यसि अविक्लवः एकार्णवे निरालोके ऋषीणामेव वर्चसा दोधूयमानां तां नावं समीरेण बलीयसा उपस्थितस्य मे शृङ्गे निबध्नीहि महा इहा उपस्थितस्य मे शृङ्गे निबध्नीहि महा अहीना अहं त्वं ऋषिभिः स्वार्धं सहनावौ उदन्वति अहं त्वं ऋषिभिः स्वार्धं सहनावौ उदन्वति विकर्षणो विचरिष्यामि यावद् ब्रह्मी निशा प्रभु मदीयं महिमानञ्च परब्रह्मेति शब्दितं वेत्ससि अनुगृहीतं मे संप्रश्नैर्विवृतं हृदि इत्थम् आदिशो राजानं हरिरन्तर्धियतो सो अन्न वैक्षतो त्वं कालं जं ऋषिकेशोमादिशत् आस्तिर्जदर्भानो प्राक्कुलानो राजर्षि प्राक् उदन्मुखो निषोदाधरिः पादौ चिन्तयन्मत्स्वरूपिणः ततः समुद्रः उद्देलः सर्वतो प्लावयन्महिं वर्धमानो महामेघैर्वर्षद्भिषमदृशत् धायन् भगवाद् आदेशं ददृशे नावम् आगतं तमारुहो विप्रेन्द्वैर् राधाय औषधी विरुद अदायो मुमुचोर्नयो प्रीता राजन् धायस्व केशवं स वैन संकटाद् अस्माद् अवीता स्वं विधास्सति सौ अनुध्यातः स्तवो राया प्रादुरासीत् महार्णवे एको श्रृङ्गो धरो मत्सो हैमो नियूत योजन निबद्धो नावं तत्सृङ्गे यथोक्त हरिना पुरा वरत्रेणाहीना तुष्टावो मधुसूदनं श्रीरजुवाच अनादि अविद्योपोहतात्मो संविदः स्तन्मूलो संसारो परिश्रमातुरः अनादि अविद्योपोहतात्मो संविदहस्तन्मूलो संसारो परिश्रमातुरः यदृच्छये होपोश्रिता जमाप्नुयुर्विमुक्तिदो न परमो गुरुर्भवान् जनो अबोध अयं
जनो अबूद अयम निज कर्म बंदन जनो अबूद अयम निज कर्म बंदन सुखेच्छया कर्म महीयते असुखम जत सेवया त्वं विधुनोति असन्मतिम ग्रंथिम स भिन्दात् हृदयम् स नो गुरुः यत् सेवयाग्नेरिव रुद्रो रोदनं पुमानो विजह्याद् मलमात्मनस्तमः भजेत वर्णं निजमेषोऽसौ अव्यायो भूयात् स ईशः परम गुरोर्गुरः न यत्प्रसादायुतो भागलेशमन्ये च देवा गुरवो जनः स्वयं न यत्प्रसादायुतो भागलेशो मन्ये च देवा गुरवो जनः स्वयं कर्तुं समेतः प्रभवन्ति पुंसहस्तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्धस्य यथाग्रणिः कृतस्तथा जनश्वाबीदूषो अबूधो गुरु तम अर्कोद्रिक् सर्वोदृशां समीक्षनो ब्रीतो गुरुर्न स गतिं भुवत्सतां जनो जनश्यादीशोति जनो जनश्यादीशति अशोतिं गतिं चया प्रपद्येत दुरत्तयं तमः तं त्वाब्बयं ज्ञानम् अमोघमञ्जसा प्रपद्यते येन जनो नैजं पदं त्वं सर्वलोकस्य सुहृत् प्रियेश्वरो हि आत्मा गुरुर्ज्ञानम् अभीष्टसिद्धि तथापि लोको न भवन्तम् अन्नधीर्जानाति सन्त्यं हृदि बद्धकामः त्वाम् आहो देवो वरं वरेण्य त्वाम् आहं देवो वरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय छिन्धि अर्थो दीपैर्भवानो वचोभिर्ग्रन्थेन हृद्यानो विवृणु सोमुखः श्रीसुकुवाच इत्युक्तवन्तं नृपतिं भगवानादिपुरुषः मत्स्वरूपी महां वधौ विहरं सत्यम् अवबृत् पुराणसंहितां दिव्यां साङ्ख्ययोगक्रियावतीं सत्यव्रतस्य राजर्षेरात्मगुह्यम् अशेषत अश्रौषिद् ऋषिभिः सकामात्मोतत्त्वम् असंशयं नाभ्यासीनो भव भगवता प्रोक्तं ब्रह्म सनातनम् अतीतप्रलयापायो उत्थितायो सवेधसे हत्यासूरं हयग्रीवं वेदानो प्रत्यहरद् हरिः स तु सत्यव्रतराजा ज्ञानविज्ञानो संयुतः विष्णोः प्रसादात् कल्पे अस्मिन् आसीद् वैवत्सतो मनुः सत्यव्रतस्य राजर्षेर्मायामत्सस्याशो सङ्गीर्णः संवादं महदाख्यानं श्रुत्या मुच्येत किल्विषात् सत्यव्रतस्य राजर्षेर्मायामत्सस्याशो सङ्गीर्णः संवादं महदाख्यानं श्रुत्या मुच्येत किल्विषात् अवतारो हरेर्जो अयम् कीर्तयेत् अहन्यहं नरो संकल्पास्तस्यो सिद्धन्ति स जाति परमां गतिं प्रलयोपयसि धातुः सुप्तशक्तेर्मुखेभ्यो श्रुतिगणमपनीतं प्रत्युपादायो हत्या द्वितीयम् अकथयद्यो ब्रह्म सत्यव्रतानां तमहम् अखिलहेतुं जिम्बमीनं नतोऽस्मि इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्षायाम् अष्टमस्कन्धे मत्स्यावतारो चरितं नाम चतुर्विंशोऽध्यायः समाप्तः इति अनेन सह अष्टमस्कन्धः समाप्तः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः
सर्वे भद्राणि पश्यन्तु मा कश्चिद् दुःखभाग् भवेत् असतो मा सद्गमयो तमसो मा ज्योतिर्गमयो मृतोर्मा मृतोर्गमयो रावीरावीर्मा एधि वाञ्छाकल्पतरुवस्य कृपा सिन्धुभ्यो पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः।